पुराणानाम् आलयं करुणालयं नमामि भगवत्पादशङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः शास्त्राब्धिपारदृश्वानं सङ्गहीनं तपोनिधिं भजे श्रीभारतीतीर्थगुरुं भद्रौघदायकम्। तत्र अस्मद्गुरुचरणानां चरणारविन्दयोः सभक्तिश्रद्धं प्रणामान् समर्प्य भगवता बादरायणेन प्रणीतायां शारीरकमीमांसायां द्वितीयम् अत्राधिकरणम् अधिकृत्य विचारम् उपस्थापयितुमिच्छामः। इदमधिकरणं सूत्रद्वय घटितम् अत्ता चराचरग्रहणात् प्रकरणाच्च इति तत्रत्यं सूत्रद्वयम्। अत्र विषयः अस्ति कठोपनिषदन्तर्गतं यस्य ब्रह्मचक्षत्रञ्च उभे भवत ओदनः मृत्युर्यस्योपसेचनं कैत्था वेद यत्र सः इति वाक्यम्। अस्य वाक्यस्य अयमर्थः सामान्यतः अयमर्थो भवति यस्य ब्रह्मचक्षत्रञ्च ओदनः मृत्युः उपसेचनं तं सः यस्य इदं द्वयं ब्रह्मचक्षत्रञ्च ओदनः मृत्युश्च उपसेचनं सः यत्र यत्र वर्तते यत्र कल्पितः तम् इत्थं नाम एतत् स्वरूपम् इति को वेद न कोऽपि वेद इत्युक्ते यस्य यं प्रति ब्रह्मक्षत्रयोः ओदनत्वं मृत्योश्च उपसेचनत्वं सः यत्र कल्पितः तम् इत्था नाम इत्थम् ईदृशम् इति को वेद न कोऽपि। तेन तत्र कल्पनाधिष्ठानभूतस्य दुर्ज्ञेयत्वम् अनेन वाक्येन प्रतिपाद्यते। दुर्ज्ञेयत्वं विवक्षित्वा कैत्था वेद यत्र सः यत्र तम् इत्थम् इति को वेद इत्युच्यते। तथा च इति अयम् अस्य वाक्यस्य सामान्यतः अर्थः भवति। तत्र यस्य ब्रह्मचक्षत्रञ्च इत्यत्र यं प्रति ब्रह्मक्षत्रयोः ओदनत्वं मृत्योश्च उपसेचनत्वम् उच्यते प्रतिपाद्यते सः कः इति अत्र जिज्ञासा भवति। तत्र च जीवात्मा वा परमात्मा वा इति कोटिद्वयं तत्र उपस्थितं भवति। यद्यपि अग्निकोटिः अस्ति तथापि तत्र अग्निः सम्भवमात्रेण अग्निपूर्वपक्षस्तु सम्भवमात्रेण कृतः। वस्तुतः तत्र महत् तात्पर्यं नास्ति। जीवात्मा वा परमात्मा वा इत्येव अत्र मुख्यः सन्देहः भवति। जीवात्मकोटेः उत्थितिस्तु अत्र ओदनस्य प्रतिपादनात् ओदनप्रतिसम्बन्धी भोक्तैव भवितुमर्हति, परमात्मनश्च भोक्तृत्वं नास्ति, जीवः भोक्ता भवितुमर्हति, अतः अत्र जीवः प्रतिपाद्यते इति जीवकोटेरुत्थितिः भवति। परन्तु मृत्युपसेचनत्वादि हेतुना अत्र मृत्युपसेचनत्वं जीवं प्रति न सम्भवति, परमात्मानं प्रति तु सम्भवति। तत्र मृत्युपसेचनत्वप्रतिपादनेन अत्र संहर्तृत्वं प्रतिपाद्यते, संहर्तृत्वरूपः अर्थः लभ्यते। अयञ्च अर्थः परमात्मनेव सम्भवति, तथा च अत्र परमात्मा प्रतिपाद्यते इति परमात्मकोटेः उत्थितिः। एवं रीत्या कोटिद्वयस्य अत्र उत्थितिर्भवति। एवं रीत्या सन्देहे तत्र पूर्वपक्षः तत् सर्वं वक्ष्यते।
तद्वक्ष्यते। इदानीं प्राय सामान्यतः कोट्योः उत्थितिः तत्र भोक्तृत्वं प्रतीयते ओदनत्वं प्रतीयते इति कृत्वा ब्रह्मक्षत्रयोः ओदनत्वेन रूपणं कृतम् इति कृत्वा तत्प्रतिसम्बन्धिनः यत्पदार्थस्य भोक्तृत्वं प्रतीयते। ओदनशब्देन अद्यमानः अर्थः। एवम् ओदनशब्देन अद्यमानः खलु अर्थः विवक्षितः भवति। तथा च तत्प्रतिसम्बन्धिनः भोक्तृत्वं प्रतीयते। तथा च भोक्तृत्वप्रतीत्यनुरोधेन जीव एव अत्र ग्राह्यः इति भासते इति प्रतीयते इति। तत्सर्वं कथम् इत्यादिकं सर्वम् अग्रे वक्ष्यते इति। तत्र एवं रीत्या सन्देहे सति पूर्वस्मिन् अधिकरणे सर्वत्र प्रसिद्ध्यधिकरणे संभोगप्राप्तिरिति चेन्न वैशेष्यात् इति सूत्रे परमात्मनः भोक्तृत्वं नास्ति इति प्रतिपादितं। सूत्रकारैः तथा प्रतिपादितं, भाष्यकारैरपि तद्विवृतं। परमात्मनः भोक्तृत्वं नास्ति, संभोगप्राप्तिरिति चेत् परमात्मनः भोक्तृत्वप्राप्तिः इति चेत् न वैशेष्यात् इति जीवपरमात्मनोः तत्र जीवब्रह्मणोः ऐक्यस्वीकारे जीवस्य यथा भोक्तृत्वमस्ति तद्वत् परमात्मनोपि भोक्तृत्वं स्यात् इति चेत् वैशेष्यात् इति तत्र विशेषः उपपादितः अस्ति। तथा च परमात्मनः भोक्तृत्वं नास्ति इति पूर्वस्मिन् अधिकरणे प्रतिपादितं। तदुपजीव्य अत्र इदानीं पूर्वपक्षी स्वपक्षं प्रतिपादयति। अस्मिन् वाक्ये भोक्तृत्वं प्रतीयते, ओदनप्रतिपादनमस्ति इति कृत्वा तत्सम्बन्धिनः भोक्तृत्वं प्रतीयते। तच्च भोक्तृत्वं परमात्मने नैव सम्भवति। पूर्वस्मिन् अधिकरणे सूत्रकारैरेव भोक्तृत्वस्य निषिद्धत्वात्। तथा च अत्र प्रतीयमानं भोक्तृत्वं जीवात्मन्येव सम्भवति। अतः अत्र जीव एव ग्राह्यः इति तत्र पूर्वपक्षस्य उत्थितिः। तथा च उपजीव्योपजीवकभावसङ्गत्या अत्र पूर्वपक्षस्य उत्थितिः भवति। तत्र पूर्वपक्षः एवं रीत्या अत्र जीव एव प्रतिपाद्यते इति अत्र पूर्वपक्षः। तत्र सिद्धान्ती शङ्कते नन्वत्र यदि मुख्यः ओदनः प्रतिपाद्येत तदानीं तस्य भोज्यत्वमस्ति इति कृत्वा तत्प्रतिसम्बन्धिनः यत्पदार्थस्य भोक्तृत्वं मुख्यं स्यात्। परन्तु अत्र मुख्यः ओदनः नैव प्रतीयते, किन्तु ओदनत्वेन ब्रह्मक्षत्रे रूपिते, ब्रह्मक्षत्रयोः रूपणम् ओदनत्वेन कृतं। तथा च मुख्यः ओदनः यथा तण्डुलादिजन्यः ओदनः तण्डुलादिसम्पाद्यः ओदनः अत्र न प्रतीयते। यदि सः प्रतीयेत तर्हि तत्प्रतिसम्बन्धित्वं जीवस्य तत्प्रतिसम्बन्धिनः भोक्तृत्वं वास्तविकं भवति। तथा च तत्र जीवः भवति इति वक्तुं शक्येत। परन्तु अत्र मुख्यः ओदनः नैव प्रतीयते। तथा च उपचरितौदन एव अत्र प्रतीयते इति वक्तव्यम्। मुख्यौदनप्रतिसम्बन्धिनस्तु मुख्यं भोक्तृत्वं भवितुमर्हति, उपचरितौदनप्रतिसम्बन्धिनोऽपि मुख्यं भोक्तृत्वं भवेत् इति को नियमः? तथा वक्तुं न शक्यते खलु इति। तथा च किमागतम् अत्र उपचरितौदन एव प्रतीयते इति कृत्वा उपचरितौदनप्रतिसम्बन्धिनो यत्पदार्थस्य मुख्यं भोक्तृत्वम् इति नैव भवितुमर्हति। तथा च अत्र भोक्ता मुख्यः नैव भवितुमर्हति। तथा च अत्र प्रतीयमानं भोक्तृत्वं जीवस्यैव असाधारणं लिङ्गम् इति पूर्वपक्षिणः यदभिप्रेतं तन्न सङ्गच्छते खलु इति सिद्धान्तिनः अत्र आक्षेपः। तत्र पूर्वपक्षी समाधत्ते यद्यपि अत्र मुख्यः ओदनः न प्रतीयते, किन्तु ओदनत्वेन रूपणम् अत्र कृतमस्ति, तथापि इदम् ओदनत्वेन रूपणमपि तत्प्रतिसम्बन्धिनः मुख्यं भोक्तृत्वं विना नैव सम्भवति। मुख्य ओदनस्य प्रतीतिस्तु नास्ति, यद्यपि ओदनस्यैव प्रतीतिरस्ति, तथापि उपचरितौदनप्रतिसम्बन्धिनोऽपि मुख्यमेव भोक्तृत्वम् अवश्यं स्वीकर्तव्यम्, अन्यथा एवं रीत्या उपचार एव न सम्भवति इति अत्र पूर्वपक्षी समाधत्ते। मुख्यं भोक्तृत्वं तु परमात्मनि नास्ति तत्तु जीवात्मन्येव अस्ति इति। तथा च तत्र ओदनः मुख्यो वा भवतु उपचरितो वा भवतु तत्प्रतिसम्बन्धिनस्तु भोक्तृत्वं
मुख्यमेव भवेत् इति। कथमिदं लभ्यते इति चेत् तत्र एवं रीत्या प्रयोगेषु रूपकालङ्कारप्रयोगेषु एवं रीत्या दृष्टमस्ति। तत्र यस्य मृगया विनोदिनो मृगाः परनरपतयः इति प्रयोगः। यस्य मृगया विनोदिनः मृगाः परनरपतयः इत्यस्ति इति प्रयोगः। तत्र परनरपतीनां मृगत्वेन रूपणमस्ति अस्मिन् प्रयोगे। तत्र यस्य मृगया विनोदिनः इत्येव अस्ति। तत्र यः यत्पदार्थः विशेषरूपेण न निर्दिष्टः। यस्य मृगया विनोदिनः मृगाः परनरपतयः इत्यस्ति। तथा च अत्र मृगत्वेन रूपिताः ये परनरपतयः तत्प्रतिसम्बन्धी यः मृगया विनोद्यभिन्नः यत्पदार्थः सः कः कीदृशः प्रतीयते अत्र इत्युक्ते वस्तुतः मृगहन्तृत्वविशिष्टः राजैव प्रतीयते, नृप एव तत्र प्रतीयते, न तु श्रोत्रियः कोऽपि। श्रोत्रियः अत्र नैव प्रतीयते। वस्तुतः मृगहन्तृत्व यद्यपि अत्र मृगाः वस्तुतः न प्रतिपाद्यन्ते, उपचरितमृगाः एव अत्र प्रतिपाद्यन्ते। तथा च उपचरितमृगप्रतिसम्बन्धिनोऽपि यत्पदार्थस्य मुख्यं मृगहन्तृत्वमेव प्रतीयते इति अवश्यं स्वीकर्तव्यं। तथा च अत्र वस्तुतः मृगहन्ता नृप एव प्रतीयते, न तु श्रोत्रियो वा यः कश्चित्। तथा च किमागतम् इत्युक्ते यत्र केनचित् धर्मेण रूपणं क्रियते तत्र तत्प्रतिसम्बन्धिनः विवक्षितो धर्मः वस्तुत एव भवेत् इति अस्मात् प्रतीयते। तथा च प्रकृतेपि ओदनत्वेन ब्रह्मक्षत्रयोः रूपणं क्रियते चेदपि तत्प्रतिसम्बन्धिनः यत्पदार्थस्य मुख्यमेव भोक्तृत्वं भवेत् इति अवश्यं वक्तव्यम्। एवञ्च मुख्यं भोक्तृत्वं विना ओदनत्वेन रूपणमेव न सम्भवति इति पूर्वपक्षी मन्यते। तर्हि ओदनत्वेन रूपितं ब्रह्मक्षत्रञ्च तद्भोक्तृत्वं कथं सम्भवति अस्य? तद्वक्ष्यते, तत्कथम् इति अनन्तरं वक्ष्यते। अन्वैतावच्छेदकं एतावता वास्तविकं एवं तत्तु वास्तविकमेव स्वीकर्तव्यं। वास्तविकं भवेत् चेदेव इदं सम्भवति इति तत्र पूर्वपक्षी मत्वा एवं समाधत्ते इति। तथा च अत्र भोक्तृत्वं मुख्यमेव भवति, तच्च परमात्मनः न सम्भवति, जीवस्यैव सम्भवति इति कृत्वा अत्र जीव एव ग्राह्यः इति पूर्वपक्षिणा समाधानम् उक्तं। तदुपरि पुनः सिद्धान्ती शङ्कते नायं नियमः एवं रीत्या नियमः कर्तुं न शक्यते इत्युक्ते यत्र केनचित् धर्मेण रूपणं कृतं तत्र तत् रूपितपदार्थप्रतिसम्बन्धिनः पदार्थस्य विवक्षितधर्मवत्वं वास्तविकं भवेत् इति नायं नियमः इति सिद्धान्ती शङ्कते। अस्य क्वचित् व्यभिचारो दृष्टः इति। कुत्र इत्युक्ते त्वत्कृपाणभुजङ्गस्य क्षीरं विद्विषतां यशः इति प्रयोगः। तत्र विद्विषतां यशः क्षीरत्वेन रूपितम् अस्ति। अत्र तत्प्रतिसम्बन्धित्वेन प्रतीयमानः पदार्थः कृपाणपदार्थः, तस्य मुख्यं पातृत्वं नास्ति। तत्कृपाणभुजङ्गस्य क्षीरं विद्विषतां यशः, तत्कृपाणभुजङ्गस्य क्षीरं विद्विषतां यशः इति। अत्र क्षीरत्वेन रूपितं यद्यशः तत्प्रतिसम्बन्धित्वेन प्रतीयमान कृपाणपदार्थस्य वस्तुतः पातृत्वं नास्ति। पातृत्वाभावेपि यतः तस्य अचेतनत्वात् पातृत्वस्य चेतनधर्मत्वात् पातृत्वं तत्र नास्ति। तथा च पातृत्वं विनापि तत्र रूपकालङ्कारः अस्ति, उपलभ्यते। पातृत्वप्रतिपादनाय तत्कृपाणभुजङ्गस्य इति उक्तं। तथा च वस्तुतः तत्र नास्ति, वस्तुतः तत्र पातृत्वं नास्ति इति वक्तव्यं। तथा च वस्तुतः पातृत्वाभावेपि एवं रीत्या प्रयोगो दृष्टः इति कृत्वा अस्य नियमस्य पूर्वपक्षयुक्तनियमस्य अत्र व्यभिचारः भवति। तथा च प्रकृते किमागतम् इत्युक्ते ओदनत्वेन रूपितयोः ब्रह्मक्षत्रयोः प्रतिसम्बन्धी यः पदार्थः तस्य मुख्यं भोक्तृत्वं नापेक्षितम् इत्यागतम्। उभयमपि आरोपितं, तत्र भुजङ्गत्वमपि आरोपितम्। एवं भुजङ्गत्वमपि तत्र कृपाणस्य भुजङ्गत्वेन रूपणं, कृपाणस्य भुजङ्गत्वेन रूपणं कृतं। तत् कथमपि मुख्यमपि भवतु, परन्तु तत्र मुख्यं तु नास्ति, मुख्यं तु नास्ति इति। एवञ्च पूर्वपक्षयुक्तनियमस्य अत्र व्यभिचारः भवति इति। अतः तादृशनियममाश्रित्य पूर्वपक्षिणा जीवः प्रतिपादयितुं न शक्यते इत्यभिप्रायः।
किन्तु प्रकृते तु ब्रह्मक्षत्र भोक्तृत्वं नाम ब्रह्मक्षत्र ओदनत्वं यद् वर्तते तत्तु वास्तविकं भवति तत्र तु उभयमपि भोक्तृत्वं वास्तविकं भवति इति नोक्तं तन्नोक्तं खलु किमिति नाम तत्कृपाणभुजङ्गस्य किं क्षीरं विद्विषतां यशः तत्र धर्मद्वयमपि आरोपितं विधेयकुक्षौ उद्देश्यकुक्षौ अपि अत्र तु भोक्तृत्वमात्रम् आरोपितं विधेयांशस्तु वास्तविकः उपपद्यते इति न न न तथा नास्ति खलु कुत्र दाष्टान्तिके वा प्रकृतवाक्ये विषयवाक्ये न न तथा नास्ति खलु तथापि ब्रह्मक्षत्रयोः ओदनत्वम् आरोपितम् ओदनत्वम् अत्र यत्पदार्थः केवलं यः इत्येव अस्ति तत्र यस्य इत्येव अस्ति तत्र पुनः पदार्थः मुख्यः इति न मुख्यः इति न इति प्रतिसम्बन्धपदार्थः मुख्यः इति नास्ति तथा नियमो नास्ति तस्य अत्र व्यभिचारः प्रतिपादितः अस्ति तद्रूपाणभुजङ्गस्य इत्यत्र इति तथा च तत्र एवं रीत्या उक्तनियमस्य अत्र व्यभिचारः अस्ति इति कृत्वा तं नियममाश्रित्य जीव एव अत्र प्रतिपाद्यते इति वक्तुं न शक्यते खलु इति पुनः सिद्धान्तिना शङ्का कृता तत्र पूर्वपक्षी समाधत्ते यद्यपि अत्र मुख्यं पातृत्वं कृपाणपदार्थस्य नास्ति तथापि तत्प्रतीतिस्तु अस्त्येव तत्प्रतीतिस्तु तत्र भवत्येव अवश्यं तत्प्रतीतिं विना नाम अत्र पातृत्वप्रतीतिं विना एतादृशप्रयोगः नैव उपपादयितुं शक्यते एवञ्च केनचिद्धर्मेण रूपितः यः पदार्थः तत्प्रतिसम्बन्धिपदार्थस्य तेन विवक्षितधर्मप्रकारकप्रतीति विशेष्यत्वं विना एवं रीत्या रूपकं कर्तुं न शक्यते रूपकं न सम्भवति इति तु सिद्धमेव वस्तुतः तत्र सः धर्मः अस्ति वा न वा इति तु अन्यत् परन्तु तत्र प्रतीतिस्तु अपेक्षिता भवति एवञ्च अत्र प्रकृतेपि प्रतिसम्बन्धिपदार्थस्य भोक्तृत्वप्रतीतिः अवश्यं भवत्येव भोक्तृत्वप्रतीतिस्तु तत्र अनिवार्या इति तथा च भोक्तृत्वप्रतीतिश्च जीवात्मन्येव सम्भवति परमात्मनि भोक्तृत्वप्रतीतिरेव नास्ति भोक्तृत्वप्रतीतेः बाधकमस्ति अभोक्तृत्वमेव तत्र प्रतिपाद्यते इति कृत्वा भोक्तृत्वप्रतीतेः बाधकमस्ति परमात्मनि अतः तत्र भोक्तृत्वप्रतीतिस्तु अवश्यम् अपेक्षिते अत एव प्रकृतप्रयोगे नाम तत्कृपाणभुजङ्गस्य इति प्रयोगे एतादृशप्रतीतिर्जायताम् इति कृत्वैव भुजङ्गत्वेन कृपाणस्य रूपणं कृतं तत्कृपाणभुजङ्गस्य इति अत एव उक्तम् तथा च तत्र प्रतीतिः अवश्यम् अपेक्षितैव भवति इति कृत्वा तत्र प्रकृतेपि एतादृशप्रतीतिः अनिवार्या भोक्तृत्वप्रतीतिः प्रतिसम्बन्धि यत्पदार्थे अनिवार्या इति कृत्वा तत्र भोक्तृत्वेन प्रतीयमानः यच्छब्दार्थः जीवात्मा एव भवितुमर्हति न तु परमात्मा इति पुनः तत्र पूर्वपक्षी समाधत्ते तदुपरि पुनः सिद्धान्ति शङ्कते यद्येवं धर्मवत्वं नाम प्रतिसम्बन्धिनी विवक्षितधर्मवत्वं प्रातीतिकम् इत्युच्येत तर्हि वास्तविकं न इत्येव खलु आगतं तथा च तत्र किमागतं तत्कृपाणभुजङ्गस्य इत्यत्र क्षीरत्वेन रूपित यशः प्रतिसम्बन्धिपदार्थस्य पातृत्वप्रतीतिमात्रम् इति यदि स्वीक्रियते तर्हि वस्तुतः अपातृत्वमेव खलु आगतम् एवमेव प्रकृतेपि यस्य ब्रह्मच इत्यत्र यस्य ब्रह्मचक्षत्रञ्च इत्यत्र ओदनत्वेन रूपित ब्रह्मक्षत्रप्रतिसम्बन्धि यत्पदार्थस्य भोक्तृत्वप्रतीतिरेव इत्युक्ते तर्हि वस्तुतः अभोक्तृत्वमेव खलु आगतम् अभोक्तृत्वमेव तत्पर्यवसन्नं तथा च अभोक्तृत्वं वास्तविकमेव इति नास्ति खलु तर्हि अत्रापि प्रातीतिकत्वे तर्हि भोक्तृत्वमपि भोक्तृत्वस्य प्रतीतिमात्रम् इत्येव खलु आगतं तर्हि अभोक्तृत्वे एव तत्पर्यवसन्नम् इति कृत्वा यत्पदार्थः अभोक्ता एव भवति तथा च परमात्मा एव भवति इति खलु इति तद् परमात्मा भवति वा न वा इति तु अनन्तरं पूर्वपक्षिणस्तु इदमनुकूलं न भवति परमात्मा भवतु नाम परन्तु पूर्वपक्षिणस्तु नेदमनुकूलम् इति कृत्वा तत्र जीवः वस्तुतः तत्र यत्पदार्थः वस्तुतः अभोक्ता एव खलु भवति तथा च पूर्वपक्षिणः नेदमनुकूलम् इति पुनः तत्र सिद्धान्तिनः शङ्का तत्र पूर्वपक्षी वदति
प्रतीतिः एवमपि एवं रीत्यापि सत्यं यद्यपि अत्र प्रकृते तथा अस्ति परन्तु तावता तथा नियमः नास्ति इत्युक्ते प्रतिसम्बन्धिनः विवक्षितधर्मवत्वं सर्वत्र प्रातीतिकमेव इति नियमो नास्ति सर्वत्र प्रातीतिकमेव इत्यपि नियमो नास्ति सर्वत्र वास्तविकमेव इत्यपि नियमो नास्ति इदानीं तथा च प्रकृते यस्य ब्रह्म च इत्यत्रापि यत्पदार्थस्य भोक्तृत्वं प्रातीतिकमेव भवेत् इति वक्तुं न शक्यते प्रतीतिरुक्ता अस्माभिः प्रतीतिः सर्वत्र अपेक्षिता इत्येव उक्तं तादृशप्रतीतिः वास्तविकधर्ममादाय क्वचित् भवति एतादृशप्रयोगेषु क्वचित् तु कल्पितधर्ममादाय आरोपितधर्ममादाय क्वचित् भवति प्रकृते च तर्हि एतावता किमागतम् एवमपि नियमः नास्ति नाम तादृशधर्मवत्वं प्रातीतिकमेव इत्यपि नियमो नास्ति वास्तविकमेव इत्यपि नियमो नास्ति प्रातीतिकमेव इत्यपि नियमो नास्ति इति तर्हि तत्र पुनः सिद्धान्तिना उच्यते तत्र पूर्वपक्षे जीवपक्षस्य तत्र पूर्वपक्षी कञ्चन प्रयोगमपि दर्शयति यावनालभूनिवासिनां शाल्योदनशर्करापूपः इति यावनालभूनिवासिनां शाल्योदनः शर्करापूपः शाल्योदन एव यतोहि तस्य तेषां तान् प्रति शाल्योदनस्यैव दुर्लभत्वात् अतः शाल्योदनः तेषां शर्करापूपः इति प्रयोगः अत्र किं क्रियते शाल्योदनस्य शर्करापूपत्वेन रूपणमस्ति तत्प्रतिसम्बन्धिनः ये तद्देशनिवासिनः सन्ति यावनालभूनिवासिनः सन्ति तेषां वस्तुतः भोक्तृत्वमस्ति वास्तविकं भोक्तृत्वमस्ति तथा च किमागतम् इत्युक्ते अत्र यावनालभूनिवासिनां यत् भोक्तृत्वं प्रतीयते तत् वास्तविकधर्ममादाय एव तत्रूपाणभुजङ्गस्य इत्यत्र तु पातृत्वं आरोपितधर्ममादाय अत्र तु तादृशप्रतीतिः वास्तविकधर्ममादाय तेन किं प्रतीयते इत्युक्ते द्विधापि नियमो नास्ति नाम सर्वत्र प्रातीतिकधर्ममादाय एव प्रतीतिः नाम तत्र प्रतीयमानः धर्मः प्रातीतिक एव इत्यपि नास्ति प्रतीयमानः धर्मः वास्तविक एव इत्यपि नास्ति परन्तु यत्र प्रतीयमानः प्रतिसम्बन्धिधर्मः अस्ति सः वास्तविकः यत्र भवति तत्र रूपणं नास्ति यत्र आरोपित यथा तत्र रूपणमस्ति खलु इदानीम् अत्र अस्ति खलु अत्र अस्ति यावनालभूनिवासिनाम् इत्यत्र वास्तविकः धर्मः सः तथापि रूपणमस्ति अतः रूपणम् अन्यत्र अस्ति प्रतिसम्बन्धिपदार्थे यथा त्वत्कृपाणभुजङ्गस्य इत्यत्र वास्तविकं भोक्तृ पातृत्वं नास्ति इति कृत्वा कृपाणत्वेन रूपणं कृतं यत्र तु तथा रूपणं नास्ति तत्र वास्तविकमेव यत्र रूपणं वर्तते तत्र कल्पितं तथापि नास्ति यतोहि क्वचित् रूपणं नास्ति तत्र कल्पितः धर्मः भवति यथा करवालस्य ते कीर्तिः क्षीरं करवालस्य ते कीर्तिः क्षीरं करवालस्य ते वीर क्षीरं विद्विषतां यशः इति तत्र करवालस्य इत्येव अस्ति करवालभुजङ्ग कृपाणभुजङ्गस्य इति यथा अस्ति तथा नास्ति अत्र तत्तु गम्यते तत्रापि किं भवति प्रतीतिं विना करवालस्यापि पातृत्वेन प्रतीत्यनन्तरमेव पातृत्वेन प्रतीतिः तत्रापि अवश्यं भवत्येव एवं यशसः क्षीरत्वेन रूपणं तदानीमेव सङ्गच्छते एवं प्रतिसम्बन्धिपदार्थेपि रूपणार्थं किञ्चित् नोपादीयते चेदपि प्रतीतिस्तु अस्ति प्रतीतिः तत्रापि जायते इत्येव वक्तव्यं वास्तविकं नास्ति इति करवालस्य ते वीर इति सम्बोधनं खड्गः करवालस्य ते वीर क्षीरं विद्वेषतां यशः इत्यपि प्रयोगः अस्ति अत्र प्रतिसम्बन्धिनः रूपणं नास्ति रूपणं विनापि प्रयोगः कृतः अस्ति इत्येव अतः एतावता किमागतं प्रतीतिः सर्वत्र अपेक्षिता इति एतावदागतं परन्तु वास्तविकधर्ममादाय एव प्रतीतिः इति वा कल्पितं धर्मम् आरोपितं धर्ममादाय एव प्रतीतिः इति वा नियमो नास्ति इत्यागतम् किन्तु यत्र वास्तविकधर्मम् आदाय उपपादयितुं शक्यते तत्र वास्तविकं धर्मम् आदाय एव उपपादनीयम् एवम् एतावता इदानीं किमागतं पूर्वपक्षे एव सत्यम् एतावता इदानीं किमागतं द्विधापि दर्शनमस्ति प्रतीतिस्तु भवतु
द्विधापि दर्शनमस्ति इत्युक्ते तदानीं सिद्धान्ते शङ्कते तर्हि प्रकृते तत्र कल्पितं धर्ममादाय एव प्रतीतिरुपपाद्यताम् तथा च कल्पितधर्मः गृह्यते चेत् वस्तुतः सः अभोक्ता एव पर्यवस्यति खलु तथा च तद् परमात्मकोटेः तदनुकूलं भवति खलु उभयतः अपि दर्शनमस्ति चेत् वास्तविक तत्र कल्पितधर्ममादाय एव तत्र प्रतीतिर्भवतु प्रकृते तथा च तत् परमात्मप्रतिपादकानाम् अनुकूलं भवति खलु इति चेत् तत्र पूर्वपक्षी समाधत्ते यत्र वास्तविकधर्मस्य बाधकं किमप्यस्ति तत्र कल्पितधर्ममादाय प्रतीतिरुपपादनीया यदि वास्तविकधर्मस्य बाधकं किमपि नास्ति तर्हि वस्तुतः विद्यमानं धर्ममादाय एव प्रतीतिः उपपादयितुं शक्यते प्रकृते च प्रतिसम्बन्धिपदार्थस्य भोक्तृत्वे बाधकं किमपि नास्ति तथा च अत्र प्रतीतिस्तु अपेक्षिता सिद्धान्तिनां वा भवतु पूर्वपक्षिणां वा भवतु तत्र प्रतीतिः तत्र अपेक्षिता सा च प्रतीतिः कल्पितधर्ममादाय कदा उपपादनीया वास्तविकधर्मस्य बाधे उपपादनीया वास्तविकधर्मस्य अत्र बाधः नास्ति बाधकं किमपि नास्ति इति कृत्वा अत्र वास्तविकधर्म एव स्वीक्रियते वस्तुतः भोक्तृत्वमेव स्वीक्रियते इत्युक्ते सिद्धान्ति किं वक्तुं प्रयतते वास्तविकधर्मो नास्ति चेत् कल्पितधर्म एव अस्ति चेत् तर्हि वस्तुतः तद् अभोक्तृपर्यवस्यति खलु तत् सिद्धान्तिनाम् अनुकूलं भवति खलु इति सिद्धान्ति प्रयतते एवं वक्तुं सिद्धान्ति प्रयतते तत्र पूर्वपक्षी किं वदति इत्युक्ते तथा वक्तुं न शक्यते यतोहि यदि तथा वक्तुं न शक्यते यदि बाधकं किमपि अस्ति चेत् तथा वक्तव्यम् अत्र बाधकं किमपि न प्रतीयते इति कृत्वा तत्र वास्तविकधर्म एव अस्तु वास्तविक नाम भोक्तृत्वं वास्तविकमेव अस्तु जीवपरिग्रहे वास्तविकं सम्भवति तच्च अदे तत्र जीवपरिग्रहे वास्तविकं तत् सम्भवति इत्युक्ते बाधकं किमपि नास्ति इति कृत्वा वास्तविकधर्मः अस्तु वास्तविकधर्मः अस्ति चेत् जीव एव ग्राह्यः भवति न तु परमात्मा तथा च जीव एव अत्र प्रतिपाद्यः इति सिद्धान्ति पूर्वपक्षी समाधत्ते एवमपि युक्तिर्भवति वा इदानीं व्यावहारिकं स्वीकर्तव्यं वा काल्पनिकं वा इति विषये तत्र यदि तद्विरुद्धधर्मः तस्मिन् प्रतिसम्बन्धिनि पदार्थे न प्रमितः इदानीं भोक्तृत्वं कल्पितमिति वक्तव्यं भोक्तृत्वं तत्रैव कल्पयितुं शक्यते यत्र भोक्तृत्वाभावः प्रमाणान्तरेण न प्रमितः इदानीं ब्रह्मणि यदि कल्पयामः तर्हि भोक्तृत्वाभावः प्रमितः अस्ति अतः भोक्तृत्वाभाववती कल्पयितुमपि न शक्यते यत्र तदभावः इदानीं करवाले तु तत्र पातृत्वाभावः न सिद्धः प्रमाणान्तरेण अतः तत्र सिद्धः खलु पातृत्वाभावः सिद्धः खलु प्रत्यक्षतः सिद्धः खलु तत्र पातृत्वाभावः प्रत्यक्षतः सिद्ध इति कृत्वा कृपाणरूपणं क्रियते न इदानीं केनापि प्रमाणेन करवालः पातृत्वाभाववान् इति तु नास्ति खलु अस्ति खलु प्रत्यक्षेण करवालस्य अचेतनत्वं येन ज्ञातं तस्य करवालस्य पातृत्वाभावनिश्चयः भुजङ्गत्वेन रूपणं कृतं कृपाणभुजङ्ग इति तत्र भुजङ्गत्वेन रूपणं कृतं किमर्थमिदम् उक्तम् इत्युक्तौ इदानीं ब्रह्मणि भोक्तृत्वं कल्पनीयं चेत् यदि भोक्तृत्वाभावः न प्रमितः भोक्तृत्वमपि न प्रमितं न भोक्तृत्वाभावः तर्हि भोक्तृत्वं कल्पयितुं शक्यते इदानीं तु भोक्तृत्वाभावः प्रमितः अस्ति ब्रह्मणि अतः भोक्तृत्वं कल्पयितुं न शक्यते किन्तु प्रमितः इति नैव उक्तं प्रतीत इत्येव पक्षः आसीत् श्रुत्या भोक्तृत्वाभावः ब्रह्मणि प्रमितः अत एव कल्पितत्वं न अतः कल्पयितुं इदानीं भोक्तृत्वम् इत्युक्ते कल्पनमेव न सम्भवति इति कल्पितधर्ममादाय इत्यादि तु अनन्तरं परन्तु अत्र वास्तविकं भोक्तृत्वम् इत्युच्यते खलु तत् व्यावहारिकम् इत्येव व्यावहारिकं भोक्तृत्वं यतोहि वास्तविकं पारमार्थिकं भोक्तृत्वं तु नैव अस्ति कुत्रापि नास्ति जीवेपि नास्ति परमात्मने तु सुतरां नास्ति तथा च तत् कल्पितं नाम व्यावहारिकमित्येव वक्तव्यं व्यावहारिकं चेत् कल्पयितुं शक्यमिति व्यावहारिकं चेत् कल्पयितुं शक्यं तत् कथञ्चित् अतः इदानीं लौकिकपदार्थेषु बहुत्र पदार्थान्तरम् इदानीम् व्यावहारिकं यत् साधकत्व अक्षमा भवतः साधकत्व प्रकल्पने इत्यादिरीत्या तद् अत्रापि कल्पयितुं शक्यते एवं तदेव कल्पितं चेत् तत्र वास्तविकत्वं नास्ति
कल्पितं चेत् वास्तविकत्वं नास्ति इति कृत्वा तत्र परमात्मवादिनां तदनुकूलं भवति, सिद्धान्तिनाम् अनुकूलं भवति तत् इत्युक्ते भवति तत्र सिद्धान्तिनाम् अनुकूलम् उच्यते वा पूर्वपक्षिणां? पूर्वपक्षिणाम् अनुकूलम् अनुकूलम् उच्यते भवतु, तथापि भवतु इत्युक्ते तैः किमुच्यते पूर्वपक्ष नाम ब्रह्मणि कल्पनमेव न सम्भवति इति तैरुच्यते। तद्विरुद्धधर्मः प्रमितः अस्ति इति कृत्वा कल्पनमेव न सम्भवति। भोक्तृत्वं नास्ति इति श्रुत्या प्रमितमस्ति। कल्पनमेव एवं तथा च कल्पनमेव न सम्भवति। कल्पनमपि क्रियमाणं तत्र जीवात्मन्येव सम्भवति इत्यपि भवति। तथापि भवतु, कल्पनमपि क्रियमाणं जीवात्मन्येव सम्भवति, तथा च जीवात्मैव ग्राह्यः अत्र इति पूर्वपक्षिणां तदनुकूलं भवति। एवम् इयमपि एका युक्तिः भवितुमर्हति। कथं तर्हि किं सत्ताकम्? तदपि उत्कृष्टसत्ताकम् इत्युक्ते किं भवेत् तत्? जीवस्य भोक्तृत्वमपि व्यावहारिकमेव अस्ति। सत्यम्। अतः यदि ब्रह्मणि भोक्तृत्वं कल्पयामः तन्न जीववृत्ति भोक्तृत्व समसत्ताकं भवेत् खलु। तर्हि किं सत्ताकं भवेत्? किं सत्ताकम्? इदमेव प्रातिदिकमेव वक्तव्यम् इति। अतः व्यावहारिकं भोक्तृत्वम् इति पक्षः प्रायः न सम्यक्। परन्तु प्रातीतिकम् इत्युक्ते तत् अत्र प्रातीतिकम् अत्र श्रुत्या प्रति स्वीक्रियते, प्रातीतिकं भोक्तृत्वमादाय श्रुतिः प्रवर्तते इति तु न सम्भवति खलु। तथा युज्यते वा? भोक्तृत्वपदेन इदानीं कर्मफलभोक्तृत्वं तु न विवक्षितम्, उभयत्रापि न विवक्षितं, पूर्वपक्षिणो वा सिद्धान्तिनो वा। तत् किं तर्हि किं भवति? तर्हि केवलं लोकप्रसिद्धं भोक्तृत्वम् इत्युक्ते तथैव खलु। लौके ओदनः इति शब्दप्रयोगः। सत्यं। तर्हि ओदनादिभोक्तृत्वमेव पूर्वपक्षिणः अभिमतम्। अतः भोक्तृत्वम् इत्युक्ते कर्मसम्बन्धः भवेदेव खलु तत्र। कर्मफलभोक्तृत्वम् इत्युक्ते ओदनादिभोक्तृत्वमपि तादृशमेव खलु। तथापि इदानीं कर्मफलस्य भोक्तृत्वं कथञ्चित् यत् ओदनादिभोक्तृत्वं तत्र ईश्वरस्य भोक्तृत्वं नास्ति इति कथम् उच्यते? कर्मसम्बन्धो नास्ति इत्येव खलु। अतः कर्मफलसम्बन्धः आगच्छत्येव तत्र भोक्तृत्वम् उच्यते चेत् सम्भोगप्राप्तिः इति सूत्रेण तदेव खलु निषिद्धमस्ति। कर्मद्वारकमेव तद्भवति। भोक्तृत्वम् उच्यते चेत् कर्मद्वारकमेव तद्भवेत्। उभयविधमपि भोक्तृत्वं तथैव भवेत्। तथैव भवेत्। अतः भोज्यत्वं नोक्तं, भोक्तृत्वम् उक्तम्। इत्युक्ते कर्मसम्बन्धरहितं भोक्तृत्वं किमपि भवितुमर्हति वा? इदानीं सुखदुःखादिभोक्तृत्वं यदस्ति तादृशभोक्तृत्वं विनापि लोकप्रसिद्ध ओदनादिभोक्तृत्वं यद्वर्तते जीवस्य। परन्तु तदपि सुखदुःखादिजनकमेव खलु। सुखदुःखादिजनकमेव खलु तत्। अतः इदमेव भवति तत्। तदतिरिक्तं किमपि नास्ति इति इत्येव। तद् भोज्यं वा भोग्यं वा इति यदि भोग्यम् इत्युच्यते तदानीं तु ब्रह्मणः न सम्भवति। नाम सुखदुःख अन्यतर साक्षात्काररूपं भोक्तृत्वं न गलाधसंयोगानुकूलव्यापारकर्तृत्वरूपं तस्य भोक्तृत्वं भवति वा? तथा सति सुखदुःख लोके तथा न। भोगो नाम सुखदुःखपर्यन्तं गन्तव्यं तदेव खलु। भोगः इत्युक्ते सुखानुभवः दुःखानुभवः वा इत्येव खलु वक्तव्यं। तदा वयं भुङ्क्ते इति वदति, तत्काले भुङ्क्ते इति प्रयोगः, अयं भोक्ता इति प्रयोगो न भवति। गलाधसंयोगमात्रम् आदाय भुङ्क्ते इति प्रयोगः स्यात्, भोक्ता इति प्रयोगो न भवति। भोगवान् इति भोक्ता इति भोगवान् इति प्रयोगः न सम्भवति। भोगो नास्ति, परन्तु तत्र भोगः कोऽपि भवत्येव। तादृश अधसंयोगे सति कोऽपि भोगस्तु भवत्येव खलु। सुखं वा दुःखं वा भवत्येव खलु। अतः तथा एव वक्तव्यम्। एवञ्च अत्र प्रातीतिकं नाम कल्पितं भोक्तृत्वं इत्युक्ते तत्र जीवस्य प्रतिपादनं वास्तविकभोक्तृत्वमादाय सम्भवति इति कृत्वा यदि तस्य किमपि बाधकं भवति तर्हि कल्पितं भोक्तृत्वं स्वीकर्तव्यं। परन्तु जीवस्य वास्तविकं भोक्तृत्वम् अस्त्येव। तथा च वास्तविकभोक्तृत्वमादाय अत्रस्य जीवस्य प्रतिपादयितुं शक्यत्वे कुतः परमात्मा ग्राह्यः, तथा च अत्र जीव एव ग्राह्यः इति पूर्वपक्षिणा समाधानम् उक्तम्।
अपि च अत्र यस्य ब्रह्मचक्षत्रञ्च उभे भवत ओदनः इति ब्रह्मक्षत्रयोः ओदनशब्दप्रयोगः यः दृष्टः, ब्रह्मक्षत्रयोः ओदनत्वेन रूपणं यदस्ति तदपि तत्र इदानीं रूपकमपि यत्र कुत्रापि यस्य कस्यचित् न भवति। रूपकं यत्र क्रियते तत्र कञ्चन गुणमाश्रित्येव भवति, गुणमाश्रित्येव तत् क्रियते, रूपकं क्रियते। तथा च अत्र ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगोऽपि कञ्चन गुणमाश्रित्यैव कृतः इति अवश्यं वक्तव्यं। कोऽसौ गुणः इत्युक्ते भोग्यत्वरूपः गुणः, भोज्यत्वगुणः, भोज्यत्वं वा भोग्यत्वं तद्वक्ष्यते अग्रे, द्वयमपि कथञ्चित् सम्भवति अत्र इति अग्रे वक्ष्यते। भोज्यत्वं वा भोग्यत्वं वा स्वीकृत्य तत्र नाम ओदने भोज्यत्वमप्यस्ति भोग्यत्वमप्यस्ति ओदने, इमं गुणं स्वीकृत्य ब्रह्मक्षत्रयोः ओदनशब्दस्य प्रयोगः उपपादनीयः। तथा च किमागतं, भोग्यत्वगुणमादाय यदा ब्रह्मक्षत्रयोः ओदनशब्दप्रयोगः क्रियते तदानीं तादृशब्रह्मक्षत्रयोः प्रतिसम्बन्धी भोक्तैव भवेत्। यतोहि इदानीं भोग्यत्वं ओदनेऽप्यस्ति ब्रह्मक्षत्रयोरप्यस्ति, समानः गुणः उभयत्राप्यस्ति। तथा च यथा वास्तविक ओदनप्रतिसम्बन्धी भोक्तैव भवति तद्वत् भोग्यत्वगुणविशिष्ट ब्रह्मक्षत्रप्रतिसम्बन्धी अपि भोक्तैव भवितुमर्हति, वास्तविकभोक्तृत्ववानेव भवितुमर्हति इति कृत्वा तत्र कृपाणभुजङ्गस्य इत्यत्र त्वत्कृपाणभुजङ्गस्य इत्यत्र तु वास्तविकं पातृत्वं नास्ति। तत्रापि गुणः कश्चित् अन्यः भवेत्। तत्र वास्तव पातृत्वं मास्तु, परन्तु यं गुणमादाय तत्र तादृशशब्दप्रयोगः कृतः तादृशगुणप्रतिसम्बन्धी धर्मः कश्चन तत्र भवेदेव। इदानीम् अत्र कथमुपपादितमस्ति, भोग्यत्वगुणमादाय ओदनशब्दस्य ब्रह्मणि प्रयोगः नाम यत्पदार्थे ब्रह्मक्षत्रयोः प्रयोगः कृतः, ब्रह्मक्षत्रयोः प्रयोगः ओदनशब्दस्य भोग्यत्वगुणमादाय कृतः। तथा च तत्प्रतिसम्बन्धिनः भोक्तृत्वम् आवश्यकम्, यतोहि ब्रह्मक्षत्रयोः भोग्यत्वं तु वास्तविकमेव, यतोहि वस्तुतः सः गुणः तत्र अस्ति इति कृत्वा एव खलु एतत् शब्दप्रयोगः तत्र कृतः। अतः भोक्तृत्वं भोग्यत्वं तत्र वास्तविकमेव, अतः तत्प्रतिसम्बन्धिनः भोक्तृत्वमपि वास्तविकमेव भवेत्। एवमेव तत्र तत्कृपाणभुजङ्गस्य इत्यत्र तु तत्र क्षीरनिष्ठः कश्चन धर्मः अस्ति, कश्चन गुणः अस्ति, तं गुणमादाय क्षीरशब्दस्य यशसि प्रयोगः कृतः। तदानीं तत्सम्बन्धि पातृत्वं कृपाणे नास्ति इति वास्तव तत्र कश्चन विवक्षितः धर्मः कश्चित् भवति तत्र अत्र उभयमपि वास्तविकमस्ति। इत्युक्ते तत्र किं भवति इत्युक्ते विनाश्यत्वगुणः भवेत्। तत्र तत्कृपाणभुजङ्गस्य क्षीरं विद्वेषता एषः इत्युक्ते विनाश्यत्वगुणः, क्षीरेपि विनाश्यत्वगुणः अस्ति, पानेन तस्य विनाशो जायते इति, अस्य विनाशकत्वं कृपाणस्य विनाशकत्वं इति स्वीकृत्य तथा च तत्र विनाशकः प्रतीयते, कृपाणस्य विनाशकत्वं प्रतीयते, उभयमपि वास्तविकम्, उभयमपि वास्तविकम्। अत्रापि भोज्यत्वं एवञ्च तत्र किं भवति, विनाश्यत्वगुणमादाय तत्र क्षीरशब्दः यशसि प्रयुक्तः, तथा च तत्प्रतिसम्बन्धित्वेन प्रतीयमानस्य विनाशकत्वं भवति, विनाशकत्वधर्मः विवक्षितः भवति, पातृत्वं नापेक्षितं। तत्र कृपाणस्य विनाशकत्वमस्ति, परेषां राज्ञां यद्यशः तद्विनाशकत्वमस्ति कृपाणस्य इति स्वीकृत्य तत्र तथा प्रयोगः। एवञ्च तत्र विनाशकत्वं वास्तविकं, तत्र विनाशकत्वं यदस्ति तद् वास्तविकं भवति। एवमेव अत्रापि भोग्यत्वगुणमादाय ब्रह्मक्षत्रयोः ओदनशब्दप्रयोगः कृतः इति वक्तव्यं। तथा च ब्रह्मक्षत्रयोः भोग्यत्वगुणः मुख्यः वास्तविकः भवति, तत्प्रतिसम्बन्धित्वेन प्रतीयमानस्य भोक्तृत्वमपि वास्तविकमेव भवेत्। यथा तत्र विनाशकत्वं कृपाणादौ वास्तविकमस्ति, एवमेव अत्रापि विनाशकत्वं एवमेव अत्रापि भोक्तृत्वं वास्तविकं भवेत्। एतादृशगुणमादाय एव तत्र प्रयोगस्य कृतत्वात्, नाम ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगस्य कृतत्वात् इति तत्र पूर्वपक्षिणा युक्त्यन्तरमपि प्रदर्शितं। तदुपरि पुनः सिद्धान्ती शङ्कते, यदि ओदननिष्ठं भोग्यत्वम् अथवा भोज्यत्वं वा तादृशगुणमादाय
ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगः कृतः स्यात् तर्हि तत् प्रतिसम्बन्धिनः मुख्यं भोक्तृत्वं भवति तथा च पूर्वपक्षस्य तदनुकूलं भवति परन्तु तथा नास्ति ओदने विनाश्यत्वम् इत्यपि कश्चन गुणः अस्ति तादृशगुणमादाय ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगः यदि स्वीक्रियते तर्हि तत् प्रतिसम्बन्धिनः विनाशकत्वम् आयाति संहर्तृत्वम् आयाति तच्च संहर्तृत्वं जीवस्य नास्ति परमात्मनेव तत् सम्भवति इति कृत्वा सर्वजगत्संहर्तृत्वात् परमात्मनः संहर्तृत्वं परमात्मनः सम्भवति इति कृत्वा परमात्मपक्षोऽपि तत् परमात्मपक्षस्यापि इदम् अनुकूलं भवति खलु तथा च जीव एव अत्र प्रतिपाद्यते इति नियमः न सिद्ध्यति खलु परमात्मा अत्र प्रतिपाद्यते इति स्यात् खलु इति चेत् इति तत्र सिद्धान्तिनः शङ्का तत्र पूर्वपक्षी समाधत्ते ओदने भोग्यत्वगुणः प्रसिद्धः भवति ओदनगतः विशेषगुणः भोग्यत्वगुणः विनाश्यत्वगुणस्तु सामान्यगुणः तत्र विशेषगुणस्य ग्रहणसम्भवे सामान्यगुणस्य ग्रहणम् अन्याय्यं सिंहो माणवकः अग्निर्माणवकः इत्यादौ तथा दृष्टत्वात् तत्र सिंहो माणवकः इत्यादौ सिंहगतक्रौर्यादिकमेव गृह्यते शौर्यादिकमेव गृह्यते न तु तद्गतद्रव्यत्वादिकं तत् द्रव्यत्वादेः सामान्यगुणत्वात् किन्तु विशेषगुणः शौर्यादिरेव तत्र गृह्यते तद्वदत्रापि ओदनगतः विशेषगुणः इत्युक्ते भोग्यत्वगुण एव अतः तमादायैव भोग्यत्वगुणमादायैव अत्र ओदनशब्दस्य प्रवृत्तिः ओदनशब्दस्य प्रयोगः वक्तव्यः तथा च घटपटादिरपि ग्रहीतुं शक्यते एवम् ओदनस्य स्थाने अन्यथा ओदनस्य स्थाने तस्यापि विनाश्यत्वमस्ति इति सोऽपि ग्रहीतुं शक्यते यत्किञ्चित् वस्तुनापि तत्र रूपकं स्यात् इति तथा च अत्र मुख्य एव गुणः नाम अत्र विशेषगुणस्तु भोग्यत्वगुण एव भवति इति कृत्वा तदादाय एव अत्र ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगः कर्तव्यः तथा च अत्र जीव एव ग्राह्यः इति सिद्ध्यति इति तर्हि तदुपरि पुनः सिद्धान्ती शङ्कते एवं रीत्या ओदनशब्दस्य प्रयोगः उपपादितः अस्ति भोग्यत्वरूपं मुख्यं गुणमादाय विशेषगुणमादाय प्रयोगः उपपादितः अस्ति परन्तु अत्र ब्रह्मक्षत्रयोः यथा ओदनत्वेन रूपणं कृतं तद्वत् मृत्योः उपसेचनत्वेन रूपणं कृतं तथा च अत्र किं वक्तव्यं यथा भवदुक्तरीत्या पूर्वपक्षुक्तरीत्या ओदनगत विशेषगुणमादाय ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगः कृतः इत्युच्यते इति भवद्भिरुक्तं यथा तद्वत् उपसेचनगतं विशेषगुणमादाय उपसेचनशब्दस्य मृत्यौ प्रयोगः स्वीकर्तव्यः इति आगच्छति उपसेचनगतः मुख्यो गुणः कः भवति इत्युक्ते स्वयमद्यमानत्वे सति अन्यादनहेतुत्वम् अद्यमानत्वे सति अन्यादनहेतुत्वम् इति उपसेचनभूतदध्यादिगतः अयं गुणः अस्ति अद्यमानत्वे सति अन्यादनहेतुत्वम् अयमेव मुख्यो गुणः तथा च यथा ओदनशब्दस्य मुख्यं गुणमादाय प्रयोगः उपपादितः तद्वत् उपसेचनशब्दस्यापि मुख्यं गुणमादाय एव मृत्योः प्रयोगः उपपादनीयः स च न सम्भवति इदानीं कुतः इत्युक्ते तत्र जीवस्य ब्रह्मक्षत्रादि भोक्तृत्वे मृत्योः उपसेचनम् ईदृशम् उपसेचनत्वं न सम्भवति तत्र इदानीं प्रश्नः भवति जीवस्य भोग्यत्वगुणमा नाम अत्र भोग्यत्वगुणमादाय ब्रह्मक्षत्रयोः ओदनशब्दप्रयोगः क्रियते चेत् तत् प्रतिसम्बन्धिनः भोक्तृत्वम् उक्तं कीदृशं भोक्तृत्वम् अत्र भवति इति पूर्वं पृष्टं खलु कीदृशं भोक्तृत्वम् अत्र भवति इति तद्वक्तव्यं कीदृशं भोक्तृत्वम् इत्युक्ते अत्र ओदनगतमुख्यगुणमादाय प्रयोगः कर्तव्यः इत्युक्तम् ओदनगतमुख्यगुणश्च भोज्यत्वम् अथवा भोग्यत्वम् तत्र व्याघ्रादि जीवविशेषं प्रति ब्रह्मक्षत्रयोः भोज्यत्वम् अस्ति व्याघ्रादिरूपजीवविशेषं प्रति ब्रह्मक्षत्रयोः भोज्यत्वम् अस्ति अतः तथा भोज्यत्वगुणः उपपादयितुं शक्यते जीवात्मानं प्रति भोज्यत्वगुणः उपपादयितुं शक्यते ब्रह्मक्षत्रयोः अथवा भृत्यादीनां भोग्यत्वम् अस्ति जीवात्मानं प्रति कञ्चन जीवात्मानं प्रति भृत्यादीनां भोग्यत्वम् अस्ति भृत्यादयः भोग्याः आदिपदेन स्त्रियादयो ग्राह्याः तत्र भृत्यादिभोक्तृत्वं जीवात्मनः अस्ति तथा च अत्र यदि भोज्यत्वरूपगुणः स्वीक्रियते तर्हि व्याघ्रादिजीवविशेषं प्रति ब्रह्मक्षत्रयोः भोज्यत्वम् अस्ति इति उपपादयितुं
शक्यं यदत्र भोग्यत्वगुणः स्वीक्रियते तर्हि भृत्यादि भोग्यपदार्थ भृत्यादिरूपान् भोग्यान् आदाय अत्र सः प्रयोगः सूपपादः इति तथा च एवं रीत्या भोग्यत्वं भोज्यत्वं वा उपपादनीयं भवति इदानीम् उपसेचनशब्दस्य मुख्यं गुणमादाय प्रयोगः नोपपद्यते यतोहि व्याघ्रादिरूपजीवविशेषस्य ब्रह्मक्षत्रादिभोक्तुः ब्रह्मक्षत्रादिभक्षकस्य व्याघ्रादिजीवविशेषस्य मृत्युः कथम् उपसेचनं भवति मृत्योः स्वयम् अद्यमानत्वे सति अन्यादनहेतुत्वरूपम् उपसेचनत्वं मृत्योः न सम्भवति यतोहि कश्चिद्व्याघ्रः कञ्चन जीवं यदा भक्षयति तदानीं तत्र मृत्योः ईदृशम् उपसेचनत्वं नास्ति मृत्युर्न भक्षयति मृत्युमपि भक्षयन् ब्रह्मक्षत्रादिरूपं जीवमपि भक्षयति व्याघ्रः तत्र ब्रह्मक्षत्रादिभक्षणे मृत्युः सहायभूतः इत्यपि नास्ति तथा च मृत्योः एतादृशम् उपसेचनत्वम् अत्र न सम्भवति मुख्यम् उपसेचनत्वम् अत्र न सम्भवति अन्यान् भक्षयन् मृतः अन्यान् भक्षयन् तथा नास्ति स्वयं मृतः न तन्न सम्भवति स्वयं मृतः भवति चेत् मृत्योः तत्र उपसेचनत्वं नास्ति खलु स्वस्य मृतं प्रति मृत्योः उपसेचनत्वं कथं मृत्योरेव अद्यमानत्वं भवेत् अद्यमान जीवादिभक्षणे प्रयोजकत्वं च भवेत् सहायकत्वं च भवेत् अन्यान् जीवान् यदा भक्षयति हन्ति भक्षयति यदा हन्ति तदा तत्र मृत्यु उपसेचनं भवति स्वयं च म्रियते इति कृत्वा स्वयम् इत्युक्ते मृत्युः विवक्षितः स्वयम् इत्यनेन मृत्योः यतोहि स्वयम् अद्यमानत्वे सति अन्यादनहेतुत्वम् मृत्युः उपसेचनं खलु भवेत् तर्हि सः मृत्युं किं मृत्योः आश्रयेण किं अद्यमानत्वं नास्ति न स्वयं म्रियते खलु अतः मृत्युः तस्य अद्यमानः भवति कथं तथा नास्ति स्वयं वदति मृत्योरेव अयम् अद्यमानः भवति मृत्युनैव अयम् अद्यमानः भवति स्वयं मृतो भवति चेत् इति अतः तथा न भवति तथा च एवं तत्र भोगे यद्यत्र भोग्यत्वं स्वीक्रियते चेत् तत्र भृत्यादिभोगे मृत्योः उपसेचनत्वं नैव उपपादयितुं शक्यते तथा च किमागतम् उपसेचनशब्दस्य मुख्यं गुणमादाय मृत्योः प्रयोगः नैव कर्तुं शक्यते यदि ओदनशब्दस्य मुख्यगुणमादाय प्रयोगः उपपाद्येत तर्हि उपसेचनशब्दस्य मुख्यगुणमादाय प्रयोगः नैव कर्तुं शक्येत तथा च किमागतम् एकत्र मुख्यगुणपरित्यागः अवश्यं कर्तव्यः भवति जीवपक्षे एवम् एकत्र परित्यागः अवश्यं कर्तव्यः भवति तथा च अत्र मुख्यगुणपरित्यागः एकत्र मुख्यगुणपरित्यागः अवश्यं कर्तव्यः भवति अतः भवदुक्तनियमः न सिद्ध्यति मुख्यं गुणमादाय एव सर्वत्र शब्दस्य प्रवृत्तिः नाम रूपकस्थले शब्दस्य प्रयोगः मुख्यं गुणमादाय एव कर्तव्यः इति नियमो नास्ति तथा च किमागतम् इत्युक्ते अमुख्यं गुणमादाय अपि प्रयोगः कर्तुं शक्यते इत्यागतम् तर्हि अस्मदुक्तरीत्या विनाश्यत्वगुणमादाय ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगः भवतु इत्युक्ते मुख्यं गुणमादाय एव प्रयोगः कर्तव्यः इति पूर्वपक्षिणा नियमः उक्तः सः नियमः न सङ्गच्छते अनुपदमेव यदि मुख्यं गुणमादाय एकत्र ओदनशब्दप्रयोगस्य उपपादयितुं शक्यत्वेपि उपसेचनशब्दस्य मुख्यगुणपुरस्सरं प्रयोग उपपादनस्य कर्तुम् अशक्यत्वात् तथा च किमागतम् इत्युक्ते मुख्यं गुणमादाय एव तत्र प्रयोगः उपादनीयः इति नियमः न सम्भवति तथा च अमुख्योऽपि गुणः ग्रहीतुं शक्यते इत्यागतम् तथा च विनाश्यत्वगुणमादाय ओदनशब्दस्य ब्रह्मक्षत्रयोः प्रयोगः अस्तु तदानीं तत्प्रतिसम्बन्धी संहर्ता भवति तथा च तद् ईश्वरः परमात्मा एव सः भवितुमर्हति इति पुनः सिद्धान्तिना शङ्का कृता तत्र परमात्मस्वीकारपक्षे मृत्युपसेचनत्वं सङ्गच्छते यतोहि परमात्मना नियुक्तः मृत्युः सर्वान् हन्ति स्वयमपि हन्यते परमात्मना एवञ्च स्वयम् अद्यमानत्वे सति अन्यादनहेतुत्वं सम्भवति मृत्यु परमात्मानं प्रति सम्भवति इति कृत्वा तत् परमात्मपक्षणः अत्यन्तम् अनुकूलं भवति तर्हि अत्र मृत्युशब्देन किं विवक्षितम् इति वक्तव्यम् मृत्युशब्देन मृत्युरेव यमः विवक्षितः यमः विवक्षितः मृत्युर्धावति पञ्चम इति तत्र यः मृत्युः प्रतिपादितः स एव अत्र ग्राह्यः मृत्युर्धावति पञ्चम इति इत्यत्र स एव अत्र विवक्षितः इति तथा च
इदम् एवं रीत्या कुतः न भवति इति पुनः सिद्धान्तिना शङ्का कृता। तत्र पूर्वपक्षी समाधत्ते एकत्र विशेषगुणपरित्यागस्तु अवश्यं कर्तव्य एव। नाम एकस्य शब्दस्य अमुख्यगुणमादाय प्रवृत्तिस्तु अवश्यम् उपपादनीयैव। तर्हि एतादृश नाम अमुख्यगुणमादाय प्रयोगः कस्य शब्दस्य न्याय्यः इति चेत् प्रथमश्रुत ओदनशब्दापेक्षया अनन्तरश्रुत उपसेचनशब्दस्यैव तत्र अमुख्यगुणमादाय प्रयोगः उचितः भवति। प्रथमतः ओदनशब्दः यः श्रूयते तस्य यदि विनाश्यत्वगुणमादाय प्रयोगः क्रियेत तर्हि प्रथमश्रुत ओदनशब्दस्य मुख्यगुणपरित्यागपूर्वकम् अमुख्यगुणपुरस्सरं प्रयोगः स्यात्। तन्नयुज्यते। तन्नयुज्यते। प्रथमशब्दस्य मुख्यगुणमादाय एव प्रवृत्तिरस्तु। तदनुरोधेन अनन्तरं श्रुतस्य नयनं भवतु। अनन्तरं श्रुतस्य उपसेचनशब्दस्य अमुख्यगुणमादाय प्रयोगः स्वीक्रियते चेत् तत् समीचीनं भवति। अगत्य तथा अवश्यं कर्तव्यम्। इत्युक्ते एकत्र परित्यागः कर्तव्यश्चेत् तत्र द्वितीयशब्दे एव अस्तु। द्वितीयशब्दे एव मुख्यशब्दमादाय मुख्यशब्दपुरस्सरप्रयोगस्य परित्यागः अस्तु। प्रथमशब्दे तन्न न्याय्यम् इति पूर्वपक्षी वदति। किञ्च तत्र भोक्तृभोग्येव यथा साकाङ्क्षत्वं तथा उपसेचनस्य नास्ति। यतः इदानीं अस्य भोक्तृत्वनिरूपकं भोग्यत्वम् उपसेचनं तु न नित्यम् उपसेचन आकाङ्क्षितम्। अर्थात् भोक्तृत्वनिरूपकं किं वर्तते अस्य भोग्यत्वम्, अतः तस्य मुख्यत्वम्। उपसेचनं तु भोक्तृत्वनिरूपकं न भवति। ततोपि तस्य गौणः अर्थः कल्पयितुं शक्यते। अतः तस्यैव गौणः अर्थः न्याय्यः इति। तथा च किमागतम् इत्युक्ते ओदनशब्दस्य मुख्यगुणमादाय एव प्रवृत्तिः उपपादनीया इति तु भवति। तथा च जीव एव अत्र प्रतिपाद्यते इत्यागच्छति। तर्हि इदानीम् उपसेचनशब्दस्य कथमत्र प्रयोगः इति उपपादनीयम्। यतोहि तत्र ब्रह्मक्षत्रयोः भोक्तृत्वे मृत्योः उपसेचनत्वं मुख्यं न सम्भवति इत्युक्तं। तर्हि उपसेचनशब्दप्रयोगस्य अत्र उपपत्तिः वक्तव्या। कथम् इत्युक्ते तत्र उपसेचनशब्देन अबाधकत्वं विवक्षितम्। अबाधकत्वगुणमादाय उपसेचनशब्दस्य प्रयोगः कृतः। इत्युक्ते इदानीं मुख्यं गुणमादाय प्रयोगः कर्तुं न शक्यते इत्युक्ते यः कोऽपि इदानीम् उपपत्त्यर्थं यः गुणः लभ्यते तादृशं कञ्चन गुणमादाय प्रयोगः उपपादनीयः। कथम्? अत्र अबाधकत्वम् इति कश्चन गुणः अस्ति। तत्र उपसेचने भोक्त्रबाधकत्वम् इति कश्चन गुणः अस्ति। भोक्तृपकारकत्वमेव अस्ति, भोक्तृबाधकत्वं नास्ति उपसेचनस्य। अस्तु नाम स्थाल्याः भवतु नाम अत्रापि अस्ति खलु। अत्र अस्ति खलु प्रकृति इदम् अत्र अस्ति तदलम् अस्माकं स्थाली न प्रकृता। एवं स्थाली न प्रकृता इति। एवञ्च तत्र अबाधकत्वम् इति कश्चन गुणः अस्ति। तं गुणमादाय उपसेचनशब्दः मृत्युः प्रयुक्तः इति स्वीकर्तव्यं। तर्हि मृत्योः अबाधकत्वं कथम् इत्युक्ते तत्र भोक्ता जीवः स च चैतन्यस्वरूपः, मृत्युरपि चैतन्यस्वरूपः। मृत्योः चैतन्यस्वरूपबाधकत्वं नास्ति, देहादिबाधकत्वमेव दृष्टं। मृत्योः देहादिसंहर्तृत्वमेव अस्ति, न तु चैतन्यसंहर्तृत्वम्। एवं रीत्या कथञ्चित् उपपादनीयम्। चैतन्यस्य नाशो नास्ति इति कृत्वा जीवस्य चैतन्यरूपत्वात् चैतन्यनाशकत्वं नास्ति इति कृत्वा एवं रीत्या कथञ्चित् उपपादनं कर्तव्यम्। एवञ्च चैतन्यस्य भोक्तृत्वमपि नास्ति। चैतन्यस्य भोक्तृत्वमपि वक्तुं न शक्यते। चैतन्यस्य भोक्तृत्वं मृत्युनाश्यत्वं नास्ति। मृत्युनाश्यत्वं नास्ति। एवं चैतन्यस्य केवलस्य भोक्तृत्वमपि नास्ति। तत्र चैतन्यस्य केवलस्य भोक्तृत्वं नास्ति इत्युक्ते इदं कथञ्चित् उपपादनीयं। तत्र शरीरविशिष्टस्य भोक्तृत्वम् उपपादनीयं। शरीरविशिष्टस्य चैतन्यस्य भोक्तृत्वम् उपपादनीयम्। अत्र चेतनांशे बाधकत्वं नास्ति इति उपपादनीयम्। बाधकत्वाभावः चैतन्यांशमादाय, भोक्तृत्वम् उपाधिविशिष्टचैतन्यमादाय। एवं रीत्या उपपादनं कथञ्चित् कर्तव्यमेव खलु। उपसेचनस्य गौणत्वात् एवं रीत्या उपपादनं कर्तव्यम्। इत्युक्ते एकदेशमादाय चैतन्यबाधकत्वं नास्ति,
इति कृत्वा अबाधकत्वं तत्र उपपद्यते इति वक्तव्यम् इति एवं रीत्या तथा च अत्र उपसेचनत्वम् एवं रीत्या उपपादनीयं तथा च अत्र ओदनत्वेन रूपितयोः ब्रह्मक्षत्रयोः प्रतिसम्बन्धित्वेन प्रतीयमानः पदार्थः यत्पदार्थः जीव एव भवितुमर्हति न तु परमात्मा इत्येवम् एतावान् अत्र पूर्वपक्षः ततः सिद्धान्तः उच्यते सूत्रकारैः सिद्धान्तः उक्तः अत्ताचराचरग्रहणात् एवं पूर्वपक्षे प्राप्ते अत्ताचराचरग्रहणात् इति सिद्धान्तं सूत्रकाराः आहुः इति सूत्रेण सिद्धान्तम् आहुः अत्र अत्ता नाम यः ओदनप्रतिसम्बन्धित्वेन प्रतीयमानः यः अत्ता सः परमात्मैव चराचरग्रहणात् चराचरात्मकस्य प्रपञ्चस्य अत्र ग्रहणात् अत्र उपपादनात् तत्र अत्ता परमात्मैव इति सूत्रस्य अर्थः तथा च चराचरात्मकप्रपञ्चस्य अत्र उपपाद्यमानत्वात् चराचरात्मकप्रपञ्च भोक्ता कोऽपि जीवः न प्रसिद्धः इति कृत्वा चराचरात्मकस्य कृत्स्नस्य प्रपञ्चस्य भोक्ता कोऽपि जीवः न प्रसिद्धः इति कृत्वा अत्र अतृत्वं नैव प्रतीयते अतृत्वं नैव ग्राह्यम् इत्युक्ते चराचरात्मकप्रपञ्चस्य भोक्ता जीवस्तु न भवितुमर्हति तस्य एकदेशमात्रभोक्तृत्वात् परमात्मापि न भवितुमर्हति तस्य भोक्तृत्वस्यैव अभावात् अतः चराचरात्मकप्रपञ्चभोक्तृत्वं यदस्ति तत् संहर्तृत्वरूपमेव तथा च चराचरात्मकग्रहणस्य सत्त्वात् तत् संहर्ता तद्भोक्तृत्वं संहर्तृत्वरूपमेव तच्च परमात्मन्येव सम्भवति अतः परमात्मा एव अत्र ग्राह्यः इति सूत्रस्य अर्थः तदुपरि प्रश्नः भवति चराचरग्रहणं कुत्र अस्ति अत्र चराचर नास्ति श्रुतौ नास्ति कार्त्स्न्यलाभः कथं चराचरग्रहणः इत्यत्र कार्त्स्न्यं कथं लभ्यते किं तदेव वक्ष्यते तदेव वक्तव्यम् अयमेव प्रश्नः अनुपदं जायते तत्र समाधानं तदुपपाद्यते नन्वत्र मन्त्रे यस्य ब्रह्मचक्षत्रं च इति ब्रह्मक्षत्रयोरेव ग्रहणमस्ति चराचरात्मकप्रपञ्चस्य ग्रहणं तु नास्ति अतः चराचरात्मकप्रपञ्चस्य ग्रहणमस्ति इति कृत्वा तत् भोक्तृत्वं संहर्तृत्वमेव तच्च परमात्मनेव अतः परमात्मा एव ग्राह्यः इत्येतत् सर्वं कथम् उपपादयितुं शक्यते इति चेत् अत्र ब्रूमः ब्रह्मक्षत्रयोः ओदनत्वेन रूपणमस्ति मृत्योः उपसेचनत्वेन रूपणमस्ति तेन किं प्रतीयते इत्युक्ते तत्र ग्रन्थकारैरुक्तं दध्यन्नरीत्या प्रतीतिः भवति इति कः अर्थः विवक्षितः इत्युक्ते यथा दध्युपसिक्तमन्नम् इत्युक्ते कृत्स्नं दध्युपसिक्तमन्नं प्रतीयते दध्युपसिक्तत्ववशात् तत्र दध्युपसिक्तं यत्किञ्चिदन्नं भवति तत्सर्वमपि लभ्यते न तु तदेकदेशः एवमेव अत्र मृत्योरुपसेचनत्वम् उक्तम् इति कृत्वा मृत्यूपसिक्तं सर्वमपि मृत्युश्च हन्ता प्रसिद्धः विनाशकः प्रसिद्धः मृत्युः विनाशकेन मृत्युना उपसिक्तम् इत्युक्ते विनाशिवस्तुमात्रं लभ्यते इति तथा च विनाशिना मृत्युना उपसिक्तं वस्तु इत्युक्ते यद्यन्नश्यति लोके तत्सर्वमपि लभ्यते न तु ब्रह्मक्षत्रमात्रम् इति तथा च मृत्यूपसिक्तत्ववशात् अत्र विनाशवस्तुमात्रम् अत्र लभ्यते विनाशिवस्तुमात्रं च चराचरात्मकप्रपञ्च एव तथा च चराचरात्मकप्रपञ्चस्य अत्र विनाशित्वात् अत्र विनाशिवस्तुमात्रं ग्राह्यम् अत एव इदं स्वरसं भवति मृत्योः उपसेचनत्वकथनम् अपि अत्रैव उपयुज्यते मृत्योः उपसेचनत्वं कुतः प्रतिपादनीयम् अन्यस्य यस्य कस्यचित् उपसेचनत्वं कुतो नोक्तं मृत्योरेव उपसेचनत्वं कुतः उक्तम् इत्युक्ते एतदर्थमेव इत्युक्ते मृत्यूपसिक्तत्वेन सर्वस्यापि विनाशिवस्तुनः ग्रहणम् अत्र भवतु इति मत्वैव श्रुत्या मृत्यूपसेचनत्वम् उपपादितम् मृत्युसहितस्य तदपि अस्ति मृत्युसहितस्य यतोहि उपसेचनत्वबलात् तदपि सोऽप्यंशः लभ्यते अत एव मृत्योरुपसेचनत्वम् आयाति इति मृत्योरुपसेचनत्वम् इति कृत्वा मृत्युसहितस्य इत्यपि आगच्छति यतोहि स्वयमद्यमानत्वम् इति तु अस्ति एव मृत्युपसेचनपदाभावे अपि इदं लब्धुं शक्यते वा केवलं ब्रह्मक्षत्रयोः प्राधान्यात् तच्च उभयशब्दाभ्यामेव परन्तु तत् स्पष्टं न लभ्यते तथा उभे इत्युक्तत्वात् तत्र उपलक्षणम् उभे इत्युक्तत्वात् भाष्ये तु तथैव उक्तं केवलं ब्रह्मक्षत्रपदसत्वात्
तदुपलक्षितं जगत् सर्वम् अत्र भोग्यत्वेन प्रतीयते। उपलक्षितमिति कथं लभ्यते इति चेत् मृत्योपसेचनं। यद्यपि भाष्ये उक्तं तस्यैव विवरणमिदम् इति स्वीकर्तव्यम्। आक्षेपः भवितुम् एवमेवम् अन्यथा एवं भाष्ये उक्तम् इति सत्यं तस्यैव एतत् सर्वमपि विवरणं दीक्षितेः एतत् सर्वमपि विवरणं भाष्यस्यैव विवरणं कृतम् इति अवश्यं वक्तव्यम्। अन्यथा ब्रह्मक्षत्रयोः ग्रहणात् मृत्योः ग्रहणं नास्ति, एवञ्च एकदेशः त्यक्तः भवति। तदानीं तु सर्वस्यापि संहर्ता इति अर्थो न लभ्यते। एवम् इति अयुत्था वेद यत्र सः इत्यस्ति खलु, जीवपक्षे स्वरसतः सङ्गच्छते जीवस्य कल्पितत्वात्। परमात्मा ग्रहणे पक्षे तत् सम्भवति। तद्वक्ष्यते, तदपि वक्ष्यते, एवं तद्वक्ष्यते इति। एवञ्च अत्र तथा च मृत्यूपसिक्तं विनाशिवस्तुमात्रम् अत्र ग्राह्यम् इति कृत्वैव मृत्योः उपसेचनत्वं श्रुत्या बोधितं। तथा च चराचरात्मकस्य कृत्स्नस्य प्रपञ्चस्य अतृत्वम् अत्र बोध्यते। तच्च अतृत्वं संहर्तृत्वरूपमेव भवति इति कृत्वा संहर्ता परमात्मा एव अत्र ग्राह्यः इति तत्र सिद्धान्तः। तत्र प्रश्नः भवति, एतावता तर्हि मृत्योः उपसेचनत्वं स्वयम् अद्यमानत्वे सति अन्यादनहेतुत्वरूपम् आदायैव इदमुक्तम् इत्यागतम्। एतादृशं स्वयम् अद्यमानत्वे स्वयं संह्रियमाणत्वे सति अन्यसंहारहेतुत्वम् इत्येवम् इत्येतादृशम् उपसेचनत्वमादाय एव एतद् सिद्धान्तिना उपपादितम् इत्यागतं। तर्हि तदुपरि पूर्वपक्षी शङ्कते यद्येवं भवद्भिरुच्यते अस्मिन् पक्षे ब्रह्मक्षत्रयोः भोज्यत्वं वा भोग्यत्वं वा न सम्भवति अस्मिन् पक्षे। यतोहि तत्र मृत्योः ईदृशम् उपसेचनत्वं स्वीक्रियते चेत् तदानीं भोग्यत्वं न सम्भवति। यतोहि इदानीम् एतादृशम् उपसेचनत्वम् आदाय अत्र प्रतिसम्बन्धिपदार्थः परमात्मा इत्युक्तं। परमात्मानं प्रति ब्रह्मक्षत्रयोः भोज्यत्वं भोग्यत्वं वा नास्ति, किन्तु विनाश्यत्वमेव वक्तव्यं। विनाश्यत्वं यद्युच्येत तर्हि मुख्यः गुणः परित्यक्तः स्यात् खलु, तद्विरुद्धं भवति खलु। इदं मुख्यं गुणमादाय शब्दप्रवृत्तिः वक्तव्या, मुख्यः गुणः तत्र परित्यक्तः भवति खलु इति कश्चन दोषः पूर्वपक्षिणा शङ्कितः। तत्र सिद्धान्तिना समाधानमुच्यते, यत्र एकवाक्यता बलात् एकवाक्यता सामर्थ्यात् कस्यचित् गुणस्य लाभः भवति, तत्र स्वबुद्धि उपस्थापितः गुणः त्याज्य एव भवति इति न्यायः अत्र कश्चित् व्युत्पादितः। इत्युक्ते यथा तत्र दृष्टान्तः अयमस्ति, शर्करा अक्ता उपदध्यात् इति प्रयोगः अस्ति। तत्र एतद्वाक्यश्रवणानन्तरं तत्र अञ्जनसाधनस्य अपेक्षा भवति। शर्करा अक्ता उपदध्यात् इत्यत्र अञ्जनसाधनम् अत्र किमपि प्रतीयते। किम् अत्र अञ्जनसाधनम् इति आकाङ्क्षा भवति। तत्र अञ्जनञ्च येन केनापि द्रवद्रव्येण भवितुमर्हति। तत्र द्रवद्रव्यविशेषेण इत्येव नास्ति, येन केनापि द्रवद्रव्येण अञ्जनं कर्तुं शक्यं। तथा च अत्र अञ्जनसाधनं किम् इति आकाङ्क्षायां द्रवद्रव्यसामान्यम् अत्र उपस्थितं भवति। तथापि तत्र किं क्रियते इत्युक्ते तेजोघृतम्, इदानीम् उपलभ्यमानपाठः एवमस्ति इति तदा अयं पाठः उच्यते। ग्रन्थेषु तेजोवै इत्यस्ति, अक्ता शर्करा उपदध्यादित्यस्ति, परन्तु प्रसिद्धः पाठः शर्करा अक्ता उपदध्यादित्यस्ति, तदादाय उच्यते। तत्र तेजोघृतम् इति अस्ति, तेजोघृतम् इति तत्रैव अस्ति। तेजोघृतम् इति अर्थवादवाक्येन एतद्वाक्यस्य एकवाक्यता प्रतीयते। तथा च एकवाक्यता बलात् अञ्जनसाधनं घृतमेव इति प्रतीयते। तथा च तदेव स्वीकर्तव्यम्, अञ्जनसाधनं घृतमेव स्वीकर्तव्यं, न तु स्वबुद्ध्युपस्थापितद्रवद्रव्यसामान्यम् इति तत्र सिद्धान्तः कृतः। पूर्वतन्त्रे एवं रीत्या सिद्धान्तः कृतः। एवञ्च अत्र यत्किञ्चित् द्रवद्रव्यं स्वबुद्ध्युपस्थापितं भवति, तथापि तद्विहाय घृतरूपमेव द्रवद्रव्यम् एकवाक्यताबललब्धं स्वीक्रियते। तदेव अञ्जनसाधनत्वेन स्वीक्रियते। तेन किं प्रतीयते इत्युक्ते, यत्र एकवाक्यतादिबलात् पदार्थविशेषस्य लाभः भवति, तत्र स्वबुद्ध्युपस्थापितः पदार्थः नैव स्वीकर्तव्यः इति प्रतीयते। तथा च अत्र इदानीं मृत्युर्यस्योपसेचनम् इति एकवाक्यताबलात् इति वाक्येन एकवाक्यताबलात् ओदनस्य विनाश्यत्वगुणमादाय एव प्रवृत्तिः प्रतीयते एतादृश एकवाक्यताबलात्।
अतः स्वबुद्ध्युपस्थापितः प्रसिद्धोऽपि भोग्यत्वगुणः नैव स्वीकर्तव्यः। यतो भोग्यत्वगुणः स्वीक्रियते चेत् एकवाक्यता बाधः भवति। अपि च तत्र मृत्युर्यस्योपसेचनम् इत्यस्य वैयर्थ्यमेव भवति। मृत्युर्यस्योपसेचनं यद्यपि अबाधिकत्वादिकमादाय उपपादनं कृतं पूर्वपक्षिणा, परन्तु तदगतिकगतिकं तथा च अगतिकगतिकं तत् इदञ्च वाक्यस्य वैयर्थ्यमित्येव आगतं तथा सति इति। तथा च किमागतम् इत्युक्ते अत्र स्वबुद्ध्युपस्थापितः धर्मः भोग्यत्वगुणः तं परित्यज्य एकवाक्यताबललब्धः विनाश्यत्वगुण एव स्वीकर्तव्यः। तथा च विनाश्यत्वगुणमादाय एव ब्रह्मक्षत्रयोः ओदनशब्दप्रयोगः कृतः इत्येव स्वीकर्तव्यं। तथा च अत्र संहर्त एव प्रतीयते, परमात्मा एव सः भवितुमर्हति इति तत्र समाधानं सिद्धान्तिना उक्तं। तदुपरि पुनः पूर्वपक्षी शङ्कते, एवं सत्यपि अत्र एतावता किमागतम्, ओदनशब्दः विनाश्यत्वगुणमादाय प्रयुक्तः, उपसेचनशब्दः स्वयमद्यमानत्वे सति अन्यादनहेतुत्वं रूपम् उपसेचनत्वमादाय प्रयुक्तः, तत्र विनाशः स्वीकृतः, अद्यमानत्वं विनाश्यत्वम् इत्येव, तादृशगुणमादाय उपसेचनशब्दः प्रयुक्तः इत्येवं स्वीकर्तव्यम् इत्युक्तं। तथा च तत्र ओदनशब्दोऽपि गौणः, उपसेचनशब्दोऽपि गौणः इत्यागतम्। एतावता चराचरात्मकस्य प्रपञ्चस्य सिद्धिः ग्रहणं कथमत्र सिद्ध्यति इति पुनः पूर्वपक्षी शङ्कते। कुतः इत्युक्ते उक्तरीत्या ओदनशब्दस्य उपसेचनशब्दस्य च गौणत्वमस्ति, परन्तु ब्रह्मक्षत्रशब्दयोस्तु गौणत्वं नास्ति। ब्रह्मक्षत्रशब्दयोः गौणत्वं नास्ति इति कृत्वा ब्रह्मक्षत्रमात्रसंहर्तृत्वमेव अत्र लभ्यते। चराचरग्रहणं लभ्यते। एवं चराचरग्रहणम् एतावता नैव लभ्यते खलु। यदि उक्तरीत्या सर्वस्यापि मृत्युपसिक्तत्वमादाय सर्वस्यापि ग्रहणं क्रियेत तर्हि ब्रह्मक्षत्रशब्दयोः लाक्षणिकत्वं स्यात्, मुख्यत्वं न स्यात्। परन्तु ब्रह्मक्षत्रशब्दयोः मुख्यत्वमेव अस्ति, तयोः लाक्षणिकत्वं नास्ति। कथम् इत्युक्ते तत्र प्रयोगः अस्ति, शूर्पेण जुहोति तेन ह्यन्नं क्रियते इति वाक्यं। तत्र शूर्पेण जुहोति तेन ह्यन्नं क्रियते इति अन्नकरणत्व, तेन ह्यन्नं क्रियते इति वाक्येन अन्नकरणत्वबोधनद्वारा स्तुतिः, शूर्पस्य स्तुतिः कृता। तत्र तेन ह्यन्नं क्रियते इत्यत्र अन्नकरणत्वेन प्रतिपादनम् अस्ति इत्येतावता शूर्पशब्दस्य अन्नकरणभूतेषु सर्वेष्वपि लक्षणा इति तु नास्ति। यद्यपि तत्र तेन ह्यन्नं क्रियते इति अन्नकरणत्वेन स्तुतिः प्रतीयते, तावता शूर्पशब्दस्य इत्युक्ते तत्र अन्नकरणत्वेनैव स्तुतिरस्ति इति कृत्वा शूर्पेण जुहोति इत्यत्रापि अस्मिन् वाक्येपि अन्नकरणभूतानां सर्वेषामपि ग्रहणं कर्तव्यम् इति नास्ति। तत्र शूर्पशब्दस्य शूर्पत्वावच्छिन्नार्थकत्वमेव। एवञ्च अत्रापि मृत्युर्यस्योपसेचनम् इत्यस्ति, तावता ब्रह्मक्षत्रशब्दयोः मृत्युपसिक्तेषु नाम मृत्युपसिक्त सर्वपदार्थवाचकत्वं सर्वपदार्थलाक्षणिकत्वं स्वीकर्तव्यम् इति नास्ति, इति नैव सिद्ध्यति खलु। यथा तेन ह्यन्नं क्रियते इति अन्नकरणत्वप्रतिपादनमात्रेण शूर्पशब्दस्य अन्नकरणेषु सर्वेष्वपि द्रव्यादिष्वपि लक्षणा यथा न स्वीक्रियते, किन्तु शूर्पमात्रपरत्वं स्वीक्रियते, एवमेव अत्रापि प्रतिपादनेन मृत्युपसेचनत्वप्रतिपादने कृतेपि ब्रह्मक्षत्रशब्दयोस्तु मुख्यार्थकत्वमेव स्वीक्रियते। तथा च चराचरात्मकप्रपञ्चस्य लाभः नैव भवितुमर्हति खलु, ब्रह्मक्षत्रयोरेव लाभः भवति। इदानीं ब्रह्मक्षत्रयोः लक्षणा क्रियते चेदेव चराचरात्मकप्रपञ्चस्य लाभः भवति। अन्यथा तु किं भवति, इदानीं वाक्यस्य कः अर्थः सिद्ध्यति, मृत्युपसिक्तं ब्रह्मक्षत्रञ्च इति लभ्यते, तदेव लभ्यते, तावन्मात्रमेव लभ्यते, तावता अन्वयबाधो नास्ति इति। अपि च दोषान्तरमपि वदति पूर्वपक्षी, सिद्धान्तिना चराचरात्मकप्रपञ्चस्य ग्रहणं कर्तव्यमिति प्रतिपाद्यते, वस्तुतः तद्व्यर्थम्, ब्रह्मक्षत्रमात्रम् अत्र ग्रहीतुं शक्यम् इति। तत्र पूर्वसिद्धान्तिना उच्यते न तथा न, तत्र परमात्मनः ग्रहणार्थं चराचरात्मकप्रपञ्चस्य ग्रहणं मया क्रियते, अतः तद् आवश्यकं खलु, परमात्मप्रतिपादनार्थं तद् आवश्यकं भवति खलु इति चेत् तन्नावश्यकं। नाम चराचरात्मकप्रपञ्चग्रहणं विनापि
ब्रह्मक्षत्रग्रहणमात्रेणापि परमात्मनः एतद्वाक्ये प्रतिपाद्यत्वस्य वक्तुं शक्यत्वात् इति। कथम् इत्युक्ते अत्र इदानीं किं भवति, ब्रह्मक्षत्रशब्दयोः मुख्यार्थकत्वस्वीकारे किं भवति, ब्रह्मक्षत्रयोरेव मृत्युपसिक्तत्वं सिद्ध्यति। तदानीं किं भवति इत्युक्ते तत्र ब्रह्मक्षत्रमात्रसंहर्ता कश्चित् प्रतीयते अत्र इति वक्तव्यम्। तत्रापि ब्रह्मक्षत्रयोः सङ्कोचकाभावात् अतीत अनागत नाम प्रतिकल्पानुयायी ब्रह्मक्षत्रसंहर्तृत्वम् अत्र प्रतीयमानं संहर्तृत्वं भवति। तच्च परमात्मनः अन्यत्र न सम्भवति। तथा च परमात्मनः ग्रहणं सिद्ध्यत्येव, परमात्मप्रतिपादनं सिद्ध्यत्येव। इत्युक्ते यत्किञ्चित् नाम यस्य कस्यचित् ब्रह्मणः यस्य कस्यचित् क्षत्रस्य च हन्तृत्वं यत्र कुत्रचित् सम्भवति चेदपि सङ्कोचकाभावलब्ध निखिल ब्रह्मक्षत्रसंहर्तृत्वं परमात्मन्येव खलु सम्भवति। अतः परमात्मनः ग्रहणम् अत्र सिद्ध्यति सिद्धान्तिनोऽपि। तथा च तत्र लक्षण नाम चराचरलक्षकत्वं नावश्यकं ब्रह्मक्षत्रशब्दयोः। तदानीं ब्रह्मक्षत्रातिरिक्तस्य संहर्तृत्वं कस्य अन्यस्य भवितुमर्हति इति अद्वितीयं संहर्तृत्वं तु न सिद्ध्यति। तदपि अस्यैव भवतु, तदपि अस्यैव भवतु। तावता इत्युक्ते तदपि परमात्मनैव भवति इति अनन्तरम् उपपादनीयं भवति तावदेव। लक्षकत्वं यदि न ब्रह्मक्षत्र संहर्तृत्वञ्च परमात्मनः एव। तावता ब्रह्मक्षत्रातिरिक्तसंहर्तृत्वम् अन्यस्य इति प्रमाणं किमपि नास्ति चेत् न सिद्ध्यति। जीवस्य तु व्यावृत्तिर्जाता इति अभिप्रायः। परमात्मातिरिक्तस्य अवधारणं नास्ति, जीवस्य तु व्यावृत्तिर्जाता इति मन्यते। तथा च किमागतं एवतावता सिद्धान्तिना किमुक्तमस्ति, चराचरग्रहणादित्यनेन चराचरग्रहणमस्ति इति कृत्वा अत्र परमात्मा प्रतिपाद्यते इत्युक्तं। परन्तु चराचरग्रहणमेव अत्र व्यर्थम् असङ्गतञ्च। तथा च असङ्गतं व्यर्थं चराचरात्मकप्रपञ्चग्रहणमादाय परमात्मप्रतिपादनं सिद्धान्तिना यत्क्रियते तदसङ्गतं भवति। अतः इदं न युज्यते खलु इति पुनः पूर्वपक्षिणः शङ्का। इदं हिरण्यगर्भव्यावृत्तं कथं भवेत् लिङ्गं? यथा हिरण्यगर्भपदवी इति या वर्तते तत्र यः वर्तते स तु सर्वसंहर्ता भवत्येव खलु सत्यं कल्पान्ते। न सर्वसंहर्ता इत्युक्ते तस्यापि सोऽपि अत्र प्रतिपाद्यः स्यादिति वा? नास्ति। सर्वकल्पानुयायी ब्रह्मक्षत्रसंहर्तृत्वं तस्य नास्ति। एकः हिरण्यगर्भः इति न, हिरण्यगर्भपदवीस्थः यः स तु ब्रह्मक्षत्रसंहर्ता भवत्येव खलु। इति वक्तुं न शक्यते। न इत्युक्ते तस्यापि सकल गुरुभिरुक्तरीत्या सकलकल्पस्थितानां ब्रह्मक्षत्राणां संवर्धनं एकस्य न सम्भवति। व्यक्ति ऐक्यं यद्यपि न विवक्षितं तथापि हिरण्यगर्भस्थानीयस्तु विवक्षा सम्भवे व्यक्तिभेदेन तथा कल्पनं किमर्थम्? एवं व्यक्त्यैक्यमादाय तदुपपादयितुं शक्यते इति चेत् व्यक्तिभेदमादाय उपपादनं न सङ्गच्छते खलु। अन्ते कैत्थावेद यत्र सा इति वर्तते। तर्हि हिरण्यगर्भस्य ग्रहणेपि तादृशः हिरण्यगर्भः यत्र अस्ति इति तदप्यस्ति। तदानीं हिरण्यगर्भस्य प्रतिपाद्यत्वं न सम्भवति। एवं तस्यापि कल्पितत्वात् शुद्धे ब्रह्मणि कल्पितत्वात् इत्येवं। तथा च तत्र व्यक्तिभेदमादाय उपपादनं कर्तव्यम्। अत्र तु व्यक्त्यैक्यमादाय उपपादनं कर्तुं शक्यते खलु इति। तथा च इदं तथा एतावता किमागतम् इत्युक्ते जीवस्य इत्युक्ते असङ्गतं व्यर्थञ्च चराचरग्रहणमादाय परमात्मप्रतिपादनं कर्तुं न शक्यते। तथा च इदं न युज्यते इति पुनः पूर्वपक्षिणः शङ्का। तत्र सिद्धान्तिना समाधानमुच्यते। अत्र चराचरग्रहणम् अवश्यं कर्तव्यमेव, पूर्वपक्षिणापि चराचरग्रहणम् अवश्यं कर्तव्यमेव इति। कुतः इत्युक्ते पूर्वपक्षी इदानीं किं वदति, पूर्वपक्षिणा किम् अभिप्रेतम् इत्युक्ते ब्रह्मक्षत्रभोक्तृत्वं पूर्वपक्षिणा प्रतिपाद्यते। तत् जीवात्मन्यस्ति इति कृत्वा अत्र जीव एव ग्राह्यः इति पूर्वपक्षी वदति। तत्रापि ब्रह्मक्षत्रमात्रभोक्ता कोऽपि जीवः लोके न प्रसिद्धः। तत्र ब्रह्मक्षत्र इत्युक्ते तत्र गुणः भोग्यत्वं वा भवतु भोज्यत्वं वा भवतु, ब्रह्मक्षत्रमात्र भक्षकः व्याघ्रादिर्वा ब्रह्मक्षत्र
मात्र भृत्यादिरूपेण ब्रह्मक्षत्र मात्र भोक्ता जीवो वा लोके कोऽपि न प्रसिद्धः। तथा च तत्र कोऽपि व्याघ्रादिः ब्रह्मक्षत्र मात्र भोक्ता भक्षकः इति नास्ति, एवं तथापि भवति। अतः तत्र किं वक्तव्यं, पूर्वपक्षिणापि ब्रह्मक्षत्रादि इति अवश्यम् उपवादनीयमेव, नाम ब्रह्मक्षत्रयोः उपलक्षणत्वं स्वीकर्तव्यमेव। तथा च ब्रह्मक्षत्रादि भोक्तृत्वं तु भोक्तृत्वमेव उपवादनीयं भवति इति कृत्वा पूर्वपक्षिणोऽपि इदम् आवश्यकं, नाम उपलक्षणत्वस्वीकारः पूर्वपक्षिणोऽपि आवश्यकः। किञ्च सिद्धान्ते तु प्राधान्यात् तयोर्ग्रहणमिति उपादानं सम्भवति। पूर्वपक्षे तु व्याघ्रस्य यद् भक्षयितृत्वं तद् ब्रह्मक्षत्रविषयकमिति तु न प्रसिद्धं, तन्न प्रसिद्धं। यतोहि तेन भोक्तृत्वम् एवमेव प्रतिपाद्यते, तर्हि तत्र प्राधान्यमपि न भवति। व्याघ्रः प्राधान्येन ब्रह्मक्षत्रे भक्षयति इत्यपि नास्ति, तथापि नास्ति। सम्यक् एवं तथापि भवति। अतः अत्र ब्रह्मक्षत्र उपलक्षितः कृत्स्नः प्रपञ्चः विनाशि प्रपञ्चः अवश्यं, कृत्स्नः प्रपञ्चः अवश्यम् अत्र ग्राह्यः। तथा च तत्र चराचरलक्षकत्वं ब्रह्मक्षत्रपदयोः अवश्यं स्वीकर्तव्यमेव। तथा च मृत्यूपसेचनबलात् अत्र तत्र कृत्स्नोऽपि प्रपञ्चः अत्र अवश्यं स्वीकर्तव्यः भवति। तथा च यथा ओदनशब्दस्य गौणत्वम् उपसेचनशब्दस्य च गौणत्वम् एवमेव अत्र अस्यापि उपलक्षकत्वं लाक्षणिकत्वं ब्रह्मक्षत्रशब्दयोः लाक्षणिकत्वम् अवश्यं स्वीकर्तव्यमेव भवति इति। तथा च चराचरात्मकप्रपञ्चग्रहणात् तद्भोक्तृत्वं कस्मिन्नपि जीवे न प्रसिद्धम् इति कृत्वा तद् परमात्मनि तु भोक्तृत्वं नास्ति, संहर्तृत्वमेव अस्ति इति कृत्वा अत्र भोक्तृत्वं संहर्तृत्वरूपमेव इति स्वीकर्तव्यम् इति। तथा च अत्र परमात्मैव प्रतिपाद्यते इति अवश्यं स्वीकर्तव्यम् इति। एवम् इदं व्यर्थम् इति पूर्वपक्षिणा उक्तं, चराचरात्मकप्रपञ्चस्य ग्रहणं व्यर्थम् इति पूर्वपक्षिणा उक्तं, तदपि न सङ्गच्छते। कुतः इत्युक्ते चराचरात्मकप्रपञ्च उपलक्षकत्वम् अवश्यं स्वीकर्तव्यमेव, तदानीमेव चराचरात्मकप्रपञ्चसंहर्ता अत्र यस्य इत्यनेन इत्यत्र यच्छब्देन प्रतिपाद्यः चराचरात्मककृत्स्नप्रपञ्चसंहर्ता परमात्मा इति सिद्ध्यति। तदानीं सः यत्र इति शुद्धब्रह्मणः लाभः भवति। सः नाम मायाशबलितं ब्रह्म ईश्वरः, मायाशबलितं ब्रह्म ईश्वरः, सः अत्र यत्पदेन ग्राह्यः। स च चराचरात्मकप्रपञ्चस्य संहर्ता भवति। प्रपञ्चोपलक्षकत्वं स्वीक्रियते चेदेव तत्संहर्ता मायाशबलितः ईश्वरः लभ्यते। सः ईश्वरः सोपाधिकः यत्र निरुपाधिके ब्रह्मणि कल्पितः, तादृशं शुद्धं ब्रह्म इत्थं को वेद इत्यनेन शुद्धब्रह्मणि अस्य वाक्यस्य समन्वयः भवति। नाम संहर्तृत्वं शुद्धब्रह्मणः नास्ति खलु, संहर्तृत्वं शुद्धब्रह्मणः नास्ति खलु, सोपाधिकस्यैव तत्, मायाशबलितस्यैव तत्, एवं तटस्थं लक्षणं खलु। अवश्यं च इदं वक्तव्यं, यतोहि आरम्भे जन्माद्यस्य यतः इति ब्रह्मणः इदं लक्षणम् उक्तं, तत्र सर्वजगत् संहर्तृत्वमपि तत्र उक्तं। तत्र ब्रह्मणः लक्षणम् उक्त्वा तत्तुसमन्वयादित्यनेन सर्वेषां वेदान्तवाक्यानां समन्वयं कृत्वा प्रधानादो अतिव्याप्तिं च वारयित्वा अनन्तरं किं कृतम्, आनन्दमयाधिकरणे आरम्भे इदमेव उक्तं। तत्र सर्वेषां वेदान्तवाक्यानां ब्रह्मणि समन्वयः अस्ति इत्युक्तं। स एव समन्वयः अध्यायशेषेण निरूप्यते। तत्तद्वाक्यानि आदाय स एव समन्वयः अध्यायशेषेण प्रतिपादयिष्यते इति तत्र प्रतिज्ञा कृता, प्रतिज्ञातम् आनन्दमयाधिकरणे। तत्र तथा च तदङ्गत्वेन अत्र नाम इत्युक्ते समन्वये एव अत्र प्रदर्शनीयः भवति। यद्यत्र ईश्वरः गृह्यते, नाम परमात्मा यदि गृह्यते, मायाशबलितः ईश्वरः यदि गृह्यते, तर्हि तदधिष्ठानभूतं शुद्धं ब्रह्म अत्र लभ्यते इति कृत्वा अस्य वाक्यस्य ब्रह्मणि समन्वयः सिद्ध्यति, शुद्धे समन्वयः सिद्ध्यति। एवञ्च पूर्वं यद् लक्षणमुक्तं सर्वजगत् संहर्तृत्वघटितं लक्षणं यदुक्तं, तादृशलक्षण उपपादनपुरस्सरं शुद्धब्रह्मणि समन्वयः अस्य वाक्यस्य सिद्ध्यति, अध्यायसङ्गतिरपि तदानीं भवति इति कृत्वा
ಚರಾಚರಗ್ರಹಣಂ ಚರಾಚರೋಪಲಕ್ಷಕತ್ವಂ ನ ವ್ಯರ್ಥಂ ತದತ್ಯಂತಮ್ ಅವಶ್ಯಕಂ ಇತ್ಯಪಿ ಸಿದ್ಧಾಂತಿನ ಉಕ್ತಂ. ಅತ ಏವ ಚ ಅತ್ರ ಅನ್ಯಾಪಿ ಶಂಕಾ ವಾರಿತಾ ಭವತಿ. ಕಾ ಶಂಕಾ ಇತ್ಯುಕ್ತೆ ಅತ್ರ ಯದಿ ಶುದ್ಧಂ ಬ್ರಹ್ಮ ಪ್ರತಿಪಾದಯಿಷಿತಂ ತರ್ಹಿ ಜೀವಾತ್ಮನೋಪಿ ಗ್ರಹಣಂ ಯುಜ್ಯತೆ ಖಲು. ಜೀವಾತ್ಮನೋಪಿ ಗ್ರಹಣಂ ಭವಿತುಮರ್ಹತಿ. पूर्वम् उपृष्टं खलु. जीवात्मनः ग्रहणमपि यद्यत्र क्रियते तर्हि जीवात्मनोपि मुख्य अधिष्ठानभूतं शुद्धं ब्रह्म भवति इति कृत्वा कैत्थावेद यत्र सः इत्यनेन शुद्धस्य ब्रह्मणः लाभोऽपि भवति. अतः जीवस्यापि ग्रहणमत्र कर्तुं शक्यम् इति शङ्कायाः अपि वारणम् इदानीं भवति. कुतः इत्युक्ते जीवस्य ग्रहणं यदि क्रियते तर्हि आरम्भे यल्लक्षणमुक्तं ब्रह्मणः तत्प्रतिपादनम् अत्र न लभ्यते. तत्प्रतिपादनपुरस्सरं समन्वय शुद्धे समन्वयः नैव लभ्यते. यतो जीवस्य संहर्तृत्वं नास्ति. तदानीं जीवस्यैव अधिष्ठानभूतं शुद्धं चैतन्यं सकलजगत्सृष्टिसंहारहेतुः परमात्मनस्तु अधिष्ठानभूतविदमिति उक्तं न स्यात्. परमात्मनः अपरिग्रहे एवं परमात्मनः अपरिग्रहे सर्वजगत् संहर्तृत्वलक्षण संहर्तृत्वं यदुक्तं तत्पुरस्सरं समन्वयः अत्र न सिद्ध्यति. तत्पूर्वकः समन्वयः अत्र न सिद्ध्यति शुद्धे ब्रह्मणि. अधिष्ठानभूतं शुद्धं ब्रह्म इत्यपि उक्तं न भवति. एवम् उक्तं न भवति. एतादृशमर्थं प्रतिपादयितुमेव सूत्रे चराचरग्रहणात् इति पदमप्यस्ति. अन्यथा सूत्रे अत्ता सर्वग्रहणात् इत्येव उच्येत लाघवात्. अत्ता सर्वग्रहणात् इत्येव वक्तव्यं. सर्वमित्यनेन सर्वः प्रपञ्चः ग्राह्यः इत्यभिप्रायेण अत्ता सर्वग्रहणात् इत्येव लक्षणं कर्तुं शक्येत. परन्तु तथा न कृतम्. अत्ता चराचरग्रहणात् इत्येव कृतम्. अनेन किं लभ्यते इत्युक्ते चराचरात्मकप्रपञ्चः ग्राह्यः इति लभ्यते. यदि अत्ता सर्वग्रहणात् इत्युच्येत तर्हि किं भवति? चराचरात्मकप्रपञ्चलाभः एतादृशयुक्तिः सूत्रकारैः सूचिता न स्यात्, स्पष्टतया सूचिता न स्यात्. अपि च अत्ता सर्वग्रहणात् इत्युक्ते अत्र ब्रह्मक्षत्रयोः प्रतिपादनमस्ति इति कृत्वा सर्वे ब्राह्मणाः सर्वे क्षत्रियाः इत्यर्थः स्यात्. ब्रह्मक्षत्रजीवाः ब्रह्मक्षत्रजीवात्मानः सर्वे इत्यर्थः स्यात्. न तु तदुपलक्षितः सर्वः प्रपञ्चः इत्यर्थः स्यात्. तादृशार्थस्य लाभः स्पष्टतया न स्यात्. चराचरात्मकं चराचरग्रहणात् इति यद्युच्यते तर्हि ब्रह्मक्षत्रशब्दाभ्याम् उक्तरीत्या मृत्यूपसेचनद्वारा कृत्स्नस्यापि प्रपञ्चस्य उपलक्षणं स्वीकर्तव्यम् इत्यर्थः सिद्ध्यति. तदानीं कृत्स्नप्रपञ्चसंहर्तृत्वरूपं लक्षणमपि सूचितं भवति. तेन मायाशबलितं ब्रह्म अत्र प्रतिपादितं भवति. तदधिष्ठानभूते ब्रह्मणि शुद्धे ब्रह्मणि अस्य वाक्यस्य समन्वयः सिद्ध्यति. अतः चराचरग्रहणादिति सूत्रपदस्वारस्यमपि अत्रैव अस्ति. एवमेव सूत्रपदस्य स्वारस्यमपि उपपादनीयं भवति. अत एव चराचरग्रहणात् इति प्रतिपादनं कृतम् इति अत्र सिद्धान्तः. एतदुपरि पुनः पूर्वपक्षिणः आक्षेपः क्रियते. नन्विदं प्रकरणं जीवस्यैव खलु भवति. न जायते म्रियते, हन्ता चेन्मन्यते हन्तुं, हतश्चेन्मन्यते हतम् इत्यादि वाक्यानुरोधेन इदं प्रकरणं जीवविषयकम् अस्ति, इदं प्रकरणं जीवप्रतिपादकमस्ति इति प्रतीयते खलु इत्युक्ते तत्र सूत्रकारैः समाधानमुक्तं प्रकरणाच्च इति. इदं प्रकरणं ब्रह्मण एव न तु जीवस्य. यतोहि तत्र अन्यत्र धर्मादन्यत्रास्मात् कृतात् अन्यत्र भूताच्च भव्याच्च एतत् पश्यसि तद्वद इति नचिकेतसा पृष्टस्य ब्रह्मणः प्रतिपादनार्थम् एतत् सर्वम् आगतम् इति कृत्वा तत्र इदं प्रकरणं परमात्मन एव. एवम् अन्तेपि शोधनं प्रतिपाद्यते. तं स्वाच्छरीरात् प्रवृहेन् मुञ्जादिवेशैकान् धैर्येण तं विद्याच्छुक्रममृतम् इति इत्यनेन परमात्मन्येव अस्य समाप्तिः दृश्यते. शुद्धब्रह्मण एव प्रतिपादनपुरस्सरम् अत्र समाप्तिः प्रतिपाद्यते. तत्र तत्सर्वमपि जीवप्रतिपादनं सर्वमपि शोधनार्थम्. अत एव अन्ते अन्ते तं विद्याच्छुक्रममृतमिति इति. अंगुष्ठमात्रः पुरुषोऽन्तरात्मा सदा जनानां हृदये सन्निविष्टः तं स्वाच्छरीरात् प्रवृहेन् मुञ्जादिवेशैकान् धैर्येण तं विद्याच्छुक्रममृतम् इति प्रतिपादनमस्ति. एवञ्च अत्र शोधनं प्रतिपाद्यते. शुद्धब्रह्मणः प्रतिपादनमस्ति. तदर्थं जीवप्रतिपादनं मध्ये कृतम् इति स्वीकर्तव्यम्.
तत्र चत्वारः वराः दृष्टाः भवन्ति इति कारणात् जीवस्य उपक्रमोऽपि तत्र तस्यैव ध्येयं प्रेते इति प्रश्ने यः विषयः अन्यत्र धर्मादित्यत्रापि विषयः इत्यत्रापि विषयः तत्प्रतिपादनार्थमेव इदं जीवस्य प्रतिपादनं तु नास्ति इति एवं रीत्या वक्तव्यम् इति तत्र उक्तं। तथा च प्रकरणाच्च इत्यनेनापि इदं प्रकरणं परमात्मनेव प्रकरणं तथा एवञ्च प्रकरणादपि अस्य जीवप्रतिपादकत्वं नैव भवितुमर्हति। एवं मध्ये उपासनार्थत्वमपि अस्य नास्ति। इत्युक्ते जीवप्रतिपादकत्वं स्वीकृत्य ब्रह्मक्षत्र मात्र इत्युक्ते परमात्मपक्षेपि चराचरोपलक्षकत्वम् अस्वीकृत्य ब्रह्मक्षत्र पूर्वं किमुक्तं ब्रह्मक्षत्रमात्रसंहर्तृत्वं परमात्मनोऽपि नास्ति, ब्रह्मक्षत्रमात्रभोक्तृत्वं कस्यापि जीवस्य नास्ति, अतः चराचरोपलक्षकत्वं स्वीकर्तव्यमेव इत्युक्तं। तत्र एकः प्रश्नः भवितुमर्हति। अत्र उपासनार्थं ब्रह्मक्षत्रयोरेव ग्रहणं कर्तव्यं, ब्रह्मक्षत्रमात्र संहर्तृत्वेन परमात्मा उपास्यः इत्यपि वक्तुं न शक्यते। एवं प्रश्नः भवति, परन्तु एवमपि वक्तुं न शक्यते अस्य उपासनाप्रकरणत्वाभावात्। अतः अत्र उपासनप्रकरणत्वम् अत्र नास्ति इति कृत्वा उपासनार्थमपि इदमुच्यते इति नास्ति। तथा च चराचरात्मकप्रपञ्चोपलक्षकत्वं ब्रह्मक्षत्रपदयोः स्वीकर्तव्यमेव।